इदानीम आरप्स्यताम्। गजाननं भूतकणाधिसेवितं कपुत्तजम्बूफलसारभक्षितं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपंकजम्। सर्वेभ्यः मित्रेभ्यः सादरं नमो नमः। विश्वसंस्कृतसम्मेलने सुस्वागतम् अस्तु। प्रथमे मुरली मधवन् महोदय सुस्वागत वचनं करिष्यति, कृपया। वदने नवनी रगंधवाहं वचने तस्करचादुरी धुरीणं नयने कुहनाश्रुमाश्रयेधा चरणे कोमलतांडवं कुमारं साध्यक्षं कविसमवायं अभिवादये सर्वान् कविप्रवरान् नमस्करोमि। वाग्रूपिण्याः देव्याः संचारमार्गौ द्वौ भवतः शास्त्रं साहित्यं च आलोचनामृतरूपां द्वितीयां सरणिम् अवलम्बमानाः वयम् अत्र समवेताः काव्यपाठैः ह्लादैकमयीं तां समभ्यर्चयितुम् मधुरेण समापयेत् इति प्रमाणेन विश्वसंस्कृतसम्मेलनस्य अन्तिमकार्यक्रमरूपेण कविसमवायोऽयं समावेशितः। दर्शनानामपि दर्शनं भवति साहित्यं। तस्य रचयिता कविः शक्रिन्द्वयसम्पन्नो वर्तते। दर्शनशक्तिः प्रकाशनशक्तिः इति शक्रिन्द्वयसम्पन्नः कविः। ऋषिस्तावत् केवलम् एकशक्रिसंयुक्तः वर्तते। तस्य भारतदेशे ऋषेः उपरि कवेः स्थानं परिकल्पितः। ऋषिः केवलं दर्शनशक्रिवान् शक्रिमान् भवति। कवौ दर्शनादुपरि शब्दार्थद्वारा दर्शनस्य दर्शितस्य तत्त्वस्य प्रकाशनशक्तिरपि अस्ति। शक्तिद्वयसम्पन्नः कविः। ब्रह्मानन्दसविधवर्तिनी परां काव्यचमत्कृतिम् आस्वादयितुम् इदानीम् अवसरः प्राप्तः अनेन कविसमवायेन। नान्यपन्था विद्यते आनन्दपूर्णतायाः अवापदये। यतोहि कविमूर्धन्यैः नीलकण्ठदीक्षितैरुक्तं दृश्यते यथा स्तोदं प्रवृत्ता श्रुतिरीश्वरं हि न शाब्दिकं प्राह न तार्किकं वा ब्रूते तु तावत् कविरित्यभीक्ष्णं काष्ठा परा सा कविता ततो नः इति। कवेः सुगन्धा सुक्तिः अन्तरनुप्रवेश्य देशकालादिवर्तिनीं चमल्कृतिम् उन्नीलयति। विश्वसंस्कृतसम्मेलनसम्बन्धी कविसमवायस्य आयोजने मम अयं तार्तीयकः नाम तृतीयः अवसरः। पूर्वं मेल्बर्न् नगरे एवं हेल्सिङ्गी नगरे च सम्यग्रूपेण समायोजयितुम् अवसरो लब्ध इति मोमुद्यते मे मनः। ऐदं प्राथम्येन अन्तर्जालीयमाध्यमेन आयोजिते अस्मिन् समवाये आहत्य त्रिंशत् कवयः आमन्त्रिताः सन्ति। अस्मिन् विश्वसंस्कृतसम्मेलने कविसमवायस्य आयोजनाय अवसरं दत्तवद्भ्यः सेक्रेटरी जनरल् मेकोमस् टेलर् महोदयम् आदौ अभिनन्दामि। स्वागतम् उदीरयामि च तेषां कृते। येषां प्रयत्नं विना कार्यक्रमस्यास्य समायोजनम् अशक्यमासीत्। योजने समवायस्य शेमुषी यस्य केवला तस्य मेकोमस् प्रज्ञाम् अभिवादये अनिशम् अभिवादयते निशम्। कविसमवायस्य आध्यक्षम् अलङ्कुर्वाणाः सन्ति यशोधावल्येन प्रशोभमानाः आचार्याः राधावल्लभत्रिपाठी महोदयाः। यद्यपि ते निरङ्कुशेन प्रसिद्धाः सन्ति अद्य अस्मिन् समवाये
कविमातङ्गानां नियन्त्रणाय स्वयमेव अङ्कुशग्रहिण इति परम् अनुमोदावहं दृश्यते अथाहम् अस्यासदसपदिं वृणे त्रिपाठिनं तं कविको कविलोकवल्लभं त्रिपाठिनं तं कविलोकवल्लभं सराधिकावल्लभं अन्धरादराल् जुषद्गवीनाम् अपरपदि कुतः राधावल्लभवाणीव शोभते काव्यवल्लरी व्यास व्यासकल्पवचो यस्य नमस्तस्मै त्रिपाठिने तेषां नमो नमः त्रिपाठिनां कृते सुस्वागतवचनं वच्मि। वैशिककविसमवायस्य अस्य समुद्घाटने सर्वात्मना सर्वथा सर्वदा च सुयोग्याः भवन्ति कविकुलावतंसाः आचार्याः अभिराजराजेन्द्र महाभागाः मिश्रमहाभागाः कालिदाससमारम्य राजते यस्य भारती सदाभिराजराजेन्द्रमिश्रये इह नमो नमः। कविकुलगुरुवर्येभ्यः तेभ्यः तत् मिश्रमहाभागेभ्यः सर्वेषां पक्षतः स्वागतं प्रकाशयामि। कविसमवाय समायोजने समित्यां ये प्रसिद्धाः कवयः अङ्गभूताः आसन् तेषाम् अमूल्यं योगदानम् अधुना स्मरामि। हरिदत्त सत्यनारायणचक्रवर्ती राजेन्द्रत्रिपाठी सी एस् राधाकृष्णन् ई आर् नारायणन् प्रभृतीनां समेषां कृते सुबहुधारयामि। कविसमवायेऽस्मिन् भागं वोढुं समागतेभ्यः सर्वेभ्यः कविवर्येभ्यः प्रत्येकं प्रत्येकं स्वागतमुक्त्वा नामग्रहणं समयाभावात् साध्यं वर्तते तस्मात् सर्वेषां प्रत्येकं प्रत्येकं स्वागतमुक्त्वा निर्दिष्टसमये समयस्य परिपालनं सर्वैः करणीयमिति स्मारयित्वा विरमत्येयं जनः नमो नमः। अधुना अस्य कविसमवायस्य आध्यक्षं वोढुम् आध्यक्षभाषणं कर्तुम् एवं स्वकीयकवितां पाठयितुं च राधावल्लभत्रिपाठिमहाभागाः आमन्त्रितः। अस्मिन् कविसमवाये समुपस्थितानां सर्वेषामपि सुकवीनां सरदयानां च श्रोतॄणां स्वागतं व्याहरामि। मया आध्यक्षवक्तव्यं दातव्यम् अनन्तरं च स्वकीयं काव्यमपि प्रस्तोतव्यम्। प्रथमं त्रिषु निमेषेषु प्रायशः आध्यक्षवक्तव्यं पञ्चसु आर्यासु अहं प्रस्तौमि, अनन्तरं काव्यमपि पठिष्यामि। तत्र प्रथमा आर्या। कवितल्लज वृन्दं तं वन्दे रविन्द सदृक्षमिह भुवने सरदय हृदये नीरे लसितं नवनव सुकाव्यदलैः। आङ्ग्लभाषानुवाद सहितमेव पठिष्यामि इति मया प्रस्तावितमासीत्। आङ्ग्लानुवादः। I bow to the whole galaxy of poets, blooming like lotuses in the waters of the hearts of Saradayas with ever fresh petals of poetry. Dvitiya Arya. Asmin kavi samavaye ye ye kavayo budhashcha samavetah tebhyo ham sarvebhyo hardam suswagatam bravimi. Whosoever poets and scholars that have joined this assembly of poets, I extend hearty welcome to all of them. Tritiya Arya. Dayatam swairam vishwa kashe kujana patustvapurvodya purna prasarita pakshah samskrita vani sukavya hansoyam. Let the swan of Sanskrit poetry take a flight at her ease in the sky of this world with her wings
fully expanded. Chaturthi Arya. Vani kapi kripani sukavi janodit sadukti dharabhi manas bandhana hetun vitatan pashansh chinatuna sarvan. Let poetic speech, a rapier, with its flow or luster of saduktis coming from the sukavis, slit our nooses that become the cause of bondage of minds. Panchami antimacharya asya adhyaksh vaktavyasya. Kim prathulaistu nibandhair nirarthakairva tatha prabandhaistai. Ekaikam mama padyam radyam bhavatu saridam suridam. What is the use of voluminous plethora and bulky pieces of writings? Let each of my verses become a delight to the lovers of poetry. Iti abhi aryabhi adhyaksh vaktavyam samapya punah dhanyavadan vitirya sopagyam kavyadvayam pathami. Prathamam kavyam tatra ekameva shadul vikriditam chandah vartate garuda iti shirshakam. Anyapadesha anyoktirva iyam vartate. Akashe katino sritastu mashaka kitastatha makshika kechit kshudra vihangama api punar bhitya dayante manak uddino vitatam swapakshati tatim svairam prasarya shukhe dhanyosau garudo ya anayatitam piyushapurnam ghatam. So many mosquitoes, insects and flies sail in the sky. Some small fearful birds also dare to fly a little. There is one who stretches his wings fully at his ease in the space, takes a flight, and brings the jar full of ambrosia. He is blessed Garuda. Iti ekam kavyam. Dvitiyam kavyam. No vidyate narmada. Iti shirshakam. Narmada is not there. Narmada nama nadi. Kamam narad tum muru pravrativistana kalam jankrita. Gitam nandana kanane punaridam divyangananam swarehi ragi rupamati vibhavayati sa nirvinna chitta param swarge vastu samastamastina punasa vidyate narmada. Ragi rupamati mandavagadasya ragi narmada darshanam vina bhojanam na karoti. The melodies played by Narada, Tumburu and others are of course resounding. The divine damsels are singing songs in the celestial garden, the Nandanavana. Rani Rupmati, however, is pensive and sitting nonchalantly. Everything is there in heaven, but Narmada is not there. Dvitiyam padyam asya kavyasya. Dhyanam kvapi vidhaya shanta manasa sakash ganga tate. Hilya kalpataros tale sthitavati shanta gabhira krati. Duschakram kila rajaniti jatilam no badhate syahmana ragi holkarasya kintu nibidam sachintaya gumfita. Holkara samragi ahilya iti nama dattam ahilya iti shuddham padam bhavati intu nama yatha dattam tasyai tatha prayoji maya. She completed her meditation peacefully on the banks of Akash Ganga, calm and serene. She then sat below the kalpataru. The complications of political mayhem are no more troubling her mind. Even then, she is so uneasy. Ahilya, the queen of holkars. Antimam padyam. Anyani santi padyani atra asvin kavye, parantu padyatrayam pathami. Sampadya khalu kena chaiva vidhina, deva abhisheka kriya, pindim sviya kare, shivasya shubhadam, dhritvatvahilya sthita. Asyah kamayate bhisheka vidhaye chetasture vajalam swarge vastu samastamasti napun swarge vastu samastamasti napunasa vidyate narmada. How will the ritual of consecration for God will be performed? Holding the auspicious pindi of Lord Shiva in her hand, she sits. Her heart desires the waters of Narmada for the ritual. Everything is there in heaven, but Narmada is not there. Bhuyo bhuyo dhanyavadah. Sarvebhyo namo namah.
प्रोफेसर आर वी त्रिपाठी जी नमस्कार धन्यवाद अधुना कवि समवायस्य अस्य समुद्घाटनं कर्तुं अभिराज राजेन्द्र मिश्र महाभागं आमन्त्रये अभिराज राजेन्द्र मिश्रा जी मान्याः विद्वज्जनाः अद्य अस्मिन् वैशुके संस्कृताधिवेशने सौभाग्यवशात् वयं सर्वेपि संस्कृत मातुः कुक्षितः प्रजाताः सहोदरभूताः मित्रवर्याः पूंजीभूताः स्मः। संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः इति एतादृशं वाक्यम् अस्माभिः सर्वैः श्रुतम्। वस्तुतः इयं तावत् देवानां भाषा, परन्तु महर्षीणां कृपया इदं संस्कृतम् इदानीं तावत् मानवीयभाषापि संजाता। अस्याः भाषायाः विषये यत् किञ्चिदपि आख्येयं तत् तावत् न्यूनम् एव भविष्यति। अतएव अस्मिन् अवसरे भवतां समेषां समक्षं तत्सर्वम् अनाख्याय स्वकीयाम् एकां लघ्वीं कवितां अत्र तावत् प्रस्तौमि, यत् संस्कृतं पठित्वा अस्माभिः स्वकीये जीवने किं किम् उपलब्धं शृण्वन्तु तावत्। अज्ञानगूढतमसा जीवनमिदं प्रयीतम्, अज्ञानगूढतमसा जीवनमिदं परीतम्, जातं रवि प्रभातं ननु संस्कृतं पठित्वा, जातं रवि प्रभातं ननु संस्कृतं पठित्वा। पशुतुल्यजीवयात्रा हा हन्त धर्महीना, पशुतुल्यजीवयात्रा हा हन्त धर्महीना, विबुधा परं प्रजाता ननु संस्कृतं पठित्वा, विबुधा परं प्रजाता ननु संस्कृतं पठित्वा। प्रतिकूलमात्मनो यत् विहितं न तत्परेषां, प्रतिकूलमात्मनो यत् विहितं न तत्परेषां, द्वैपायनाद्रिहितं ननु संस्कृतं पठित्वा। प्रतिकूलमात्मनो यत् विहितं न तत्परेषां, द्वैपायनोपदेशात् ननु संस्कृतं पठित्वा। पापाय पीडनं भो पुण्याय चोपकारः, पापाय पीडनं भो पुण्याय चोपकारः, वचनद्वयं तदाप्तं ननु संस्कृतं पठित्वा, वचनद्वयं तदाप्तं ननु संस्कृतं पठित्वा। कृणवन्नु विश्वमार्यं भारतमिदं विजयते, कृणवन्नु विश्वमार्यं भारतमिदं विजयते, मनुते जगत् कुटुम्बं ननु संस्कृतं पठित्वा, मनुते जगत् कुटुम्बं ननु संस्कृतं पठित्वा। इदं वाक्यं शृण्वन्तु कृपया। स्याद्गौतमो वसिष्ठोऽप्यथ मैक्षमूलरोवा, स्याद्गौतमो वसिष्ठोऽप्यथ मैक्षमूलरोवा, जानाम्युभौ महर्षिं ननु संस्कृतं पठित्वा, जानाम्युभौ महर्षिं ननु संस्कृतं पठित्वा। स्याद्गौतमो वसिष्ठ सहि मैक्षमूलरोवा, जानाम्युभौ महर्षिं ननु संस्कृतं पठित्वा।
आचार एव धर्मो न च कोऽपि संप्रदायः आचार एव धर्मः न कोऽपि जन विशेषः धर्मं न वेद्य धर्म्यं ननु संस्कृतं पठित्वा धर्मं न वेद्य धर्म्यं ननु संस्कृतं पठित्वा मातेयमस्ति भूमिः मातेयमस्ति भूमिर् मातेयमस्ति भूमिर् दीपैर्नु संविभक्ता मातेयमस्ति भूमिर् दीपैर्नु संविभक्ता पुत्राः वयं तदीया ननु संस्कृतं पठित्वा पुत्राः वयं तदीया ननु संस्कृतं पठित्वा कर्तुं क्षमा नृशंसा कर्तुं क्षमा नृशंसा शोभाविनो किमेते आतंकवादिन कर्तुं क्षमा नृशंसा शोभाविन किमेते यद्यनुभवामि ऐक्यं ननु संस्कृतं पठित्वा कर्तुं क्षमा नृशंसा शोभाविन किमेते यद्यनुभवाम ऐक्यं ननु संस्कृतं पठित्वा अमृता अभूम यदवत् अमृता अभूम यदवत् सोमं मखेषु पीत्वा अमृता अभूम यदवत् सोमं मखेषु पीत्वा जातास्तथैव देवा सुरभारतीं पठित्वा विबुधा तथा प्रजाता ननु संस्कृतं पठित्वा धन्यवादः नमस्काराः अभिराजराजेन्द्र मिश्रा जी महोदयाः महान् सन्तोषः भवतः दर्शने भवतः भाषणं कवितां च श्रुत्वा धन्यवादः अधुना कवि समवायः अग्रे गच्छति अधुना कविवर्याः प्रोफेसर अरिन्दम चक्रवर्ती महाभागाः अमेरिका देशातः हवाई देशात् अत्र भागं वोढुमिच्छति ते आमन्त्रिताः सन्ति Okay, so I've issued an invitation. Let's try visual. If the visual doesn't work, we'll go back to audio. Then audio will do. Audio will do. Yes. Audio will yes. Do. Okay. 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 Right. Professor Arindam Chakravarti. Oh, I'm sorry. We've got him as video. Let's run with video now. Yeah. But the next from now on, it's audio only. Okay. If any problem in connectivity with any person, we can call the next person to avoid a delay. Okay. And we will give chance again. Okay. So after 3 minutes. Yeah. Can you hear that? Shrotum shaknoti va. Adhuna shrotum shaknoti. Nimesh trayat param aham vadai shyami. Nimesh chatushtayat param then pant karami. It finished. Okay. All right. So Professor Chakrabarti, please, you have 3 minutes. 4 minutes, sorry. Yes, but you have to, I am not sure I'm audible. You are audible. Okay. In Paratrinkshika Vivarani, Abhinava Gupta says, Vastu cha prashna taduttara rupam. Ya prashna rupena. मथनाति चित्तम् स्वयं धिया द्राक् प्रददाति चोत्तरम् मनोजवा सा सदया सरस्वती जिह्वाग्रनिष्ठा निवसेन ममाम्बा वन हु चर्न्स एंड स्टर्स अप द माइंड इन द फॉर्म ऑफ क्वेश्चंस एंड देन अगेन gives the quick answer herself by self-intelligence. May that mother Saraswati, who is called Manojava in the Mundaka Upanishad, kindly dwell on the tip of my tongue
You have to discount the disturbing noises. I cannot read my real poem if there is background noise. So I start now. Murkham Vedanta Vagbhir Mukharayati Muda Pratibhat Chandasa Ka Kaye Bodhendriyeshu Shwasana Gati Vidau Ka Nari Nrityate Sa Jijngasayam Mahatyam Hridaya Daharato Bhurisha Prothitayam Kali Kali Nachanya Ityati Lalita Gira Sutaram Pradurasit. Who is it? Sadhu, sadhu. Who is it who happily makes even an ignorant fool eloquent with lectures on Vedanta, delivered with rhythmic genius, Pratibhat Chandasa? Who dances and dances on perpetually in the body and in the cognitive sense organs, as well as in the movement of every breath? When such great questions arise out of the deep cavern of our heart, then this beautiful answer came out with charming words. It is Kali. It is Kali. None other than Kali. Thank you very much. Sadhu, sadhu. Shobhanam. Okay, so thank you. So now what do I do? I've got to change role to attendee. And now it's Arun Mishra. So Arun Mishra ji, please unmute your mic and we would like to hear your poem. Yes, am I audible, sir? Yes, please go ahead. But I'm not being seen here. No, anywhere. Just heard. Okay. Tarhi kavitayah shirshakam bhavati Ukraine uttaradhunika shailya virichita yam Ukraine nakshatranam abhishapah yada varshita tava sahasrare tada kasmat konat akashasya mansabhakshi pakhina agatya akhadan tvanmatrunang vakhyastata mansam tvat shishunam nistabdha hrudayam tvat pakhinam kanthajantram तद्यूनं बाहुपलं मनुष्यस्य परिचय युक्रेन देशस्य शिशूनां मलिन ललाटेषु तथैव लिखितो यथा ईश्वरस्य स्पंदित वक्षसि भृगुपद चिह्नं समर्पण मुद्रायां भुलुंठितः किव नगर्याः तारकाकाशः रम्यम् उपवनं शरीरे तुमुल क्षेपणास्त्राणि धृत्वा गायति बिभ्रष्टं सौंदर्य शतकम् कृषकस्य जबाकु पत्रे प्रतिफलिता व्योम टिट्टिभानम छाया पवन इव क्रीडति उपत्यकासु नगर सौधेषु सेना शिविरेषु विद्यालय प्रांगणेषु आतुरालयेषु मृतात्मनम आत्मग्लानिः मेघवक्षसु ज्वलति वसंत वनाग्निः राशि राशि पतितानि यत्र समिधायितानि मृत नयनानि अरक्षिते गृहांगणे पतितः दूरभेदी बाणः तस्य निस्सारित धूमेन श्वासरुद्धम् ऐश्वर्यम् दुःस्वप्नायिता अमरवर्तिका भग्न प्रासादानम् शोकगीति लये मग्नः अहंकारः जीवनालंकारः मृत तारकाणं माला अवतरति रुद्धगलो जदांधकारः दिवालोकः प्रविशति उल्लुकानम् निद्रांधेषु अबाक कोटरेषु वृत्रासुर मंत्रनादेहि नैवेद्यं पतति यथा प्रभंजन लोलुप जिह्वासु कस्य दग्ध शून्यपटे सत्यम आविर्भूताः वज्र विद्युत स्फोटाः कस्य सर सज्यायम उन्मत्ताः रक्तपिपीलिकाः प्रतिक्षणं विभाजिताः घासनिद्राः कृषि क्षेत्रेषु यदा आगतानि निसंदिग्ध बाणजानानि
Chalanaya bahu prasaresu nastani koti koti nija swapnitani. Mrutechhanam nila loke patangaiva dayanti manavatayaha antima bakyani. Karkasasma niravata nadidhara iva prabahati. Pantibaddha strusharta prarthana astatra uccharanahinam chitkurvanti. Yodhru margasya nayane jada janmantara drusyani kevalani parisishta jivana ganani. Dhanyavada. Sadhu, Ramaniyam. Marmikam. Namaskaraha, namaskaraha. Adiva Shobhanam. Dhanyavadaha. Arun Ranjan Mishraji. Dhanyavadaha. Aruna, Balusu Aparna. Sugiyam Kavitam Padhayati. Padati Amantrita. She's gone. She's disappeared. Kavita Patanaya. Namamsi. Oh, yeah, please. Aparna Vadatu Karpaya. धन्यवादः श्रूयते महाभागः श्रूयते श्रूयते नमांसि भावातीतं त्रिगुणरहितं सर्वशास्त्रार्थसारं योगे साध्यं श्रुतिषु विनुतिं योगी लोकेन पूज्यं संसारेस्मिन् विगतमनसा निश्चलानन्तकान्तिं भक्त्या नौमि प्रणवपुरुषं मुक्तिदं श्रीनिवासं सभासरस्वत्यै नमः कविसमवायस्य शक्तिः रूपेण ये विराजन्ते तेषां सर्वेषां कृते अभिवादः तथैव कविदिग्गजेभ्यः प्रणमामि च मम कवितायाः शीर्षिका कल्यनुकरणरूपा कविता इयमेव मम प्रथम कविसमवाय भागग्रहणसभा विश्ववेदिकायां संस्कृतकविताकन्यकायाः विलासान् एवं द्रष्टुं मम अवकाशः लब्धः इति समुदितास्मि अल्पारम्भः क्षेमकरः इति धिया संस्कृतवाङ्मयप्रपञ्चे प्रसिद्धान् केचन श्लोकान् स्वीकृत्य इदानीन्तनकलियुगे के विषयाः कथं परिवर्तिताः इति श्लोकरूपेण अनुकरणं कृत्वा भवतां सविधे उपस्थापयितुं प्रयत्नं करोमि मूलश्लोकः कन्या वरयते रूपं माता वित्तं पिता श्रुतं बान्धवाः कुलमिच्छन्ति मृष्टान्नमितरो जनः वरो वाञ्छति स्त्रीमात्रां पितरौ कीर्तिकाङ्क्षिणौ बन्धुर्वाञ्छति वस्त्राणि उपहारप्रियो जनः इदानीन्तनविवाह तथैव द्वितीयः मूलश्लोकः अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् अयं सखः सुतो नेति गणना कलिवासिनाम् अन्तर्जालस्थितानां तु यवनिकैव कुटुम्बकम् पापान् निवारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः परन्तु इदानीन्तनकाले लक्षणानि कथं भवति इति धर्मान् निवारयति योजयते भयाय गुह्यं विभाषति गुणान् गळे बिभर्ति गुणान् स्वगळे बिभर्ति संपद्गतं च न जहाति ऋणौ न भाति दुर्मित्रलक्षणमिदं कलिधर्मयुक्तम् अन्योश्लोकः सतेषु जायते सूरः सहस्रेषु च पण्डितः वक्ता दशसहस्रेषु दाता भवति वा न वा सतेषु जायते श्रीमान् सहस्रेषु वणिग्वरः ज्ञानी दशसहस्रेषु गुणी भवति वा न वा इयं कविता केवलं चमत्कारार्थमेव रचिता न तु श्लोकानाम् अपहासकृतार्थं न तु वा लोके दोषारोपणं कविदिग्गजसभायां मादृशानाम् अस्मादृशानाम् औत्साहिकानामपि अवकाशं दत्तवद्भ्यः सर्वेभ्यः विनयपूर्वकनमस्कारान् समर्प्य विरमामि धन्यवादाः नमस्काराः अपर्णाजी धन्यवादः अधुना चन्द्रभूषण झा
सुगीयां कवितां पठति नमस्करोमि मम ध्वनि श्रूयते वा श्रूयते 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 भवतु शोभनम् सर्वानपि कवि पुंगवान विपश्चित्तल्लजान् च नमस्कृत्य राष्ट्रभूमेः भारतस्य प्रशस्तौ कानिचन पद्यानि अहम् अत्र प्रस्तौमि यदुत्तमाङ्गपीठके हिमालये हिमान्विते चकोरबन्धुभूषणः शिवः कपर्दिकामः विराजते ददन् परामभीतिमार्तिनाशिनी नुमो वयं धराम्भितां नुमो वयं धराम्बिकां नुमो वयं धराम्भितां नुमो वयं धराम्बिकां यदङ्घ्रिपीठपूजको महार्णवो हि हिन्दकः विभूषितोऽस्ति नारिकेल कहानी Chandrabhushan, are you there, please? Yes, can you hear me? You got cut off. I'm sorry. Would you please repeat? You please yes, off sir. And on, then it will correct. What should I off? What should I switch it off? Then you can on now. You can start. Yeah, go ahead. You can start now. Okay. यदुत्तमाङ्गपीठके हिमालये हिमान्विते चकोरबन्धुभूषणः शिवः कपर्दिकामः विराजते ददन् परामभीतिमार्तिनाशिनी नुमो वयं धराम्भितां नुमो वयं धराम्बिकां नुमो वयं धराम्भितां नुमो वयं धराम्बिकां यदङ्घ्रिपीठपूजको महार्णवो हि हिन्दकः विभूषितोस्ति नारिकेल पादपप्रतानकः तटेषु रत्नमौक्तिकाकरः सुनीलवर्णकः नुमो वयं धराम्भितां नुमो वयं धराम्बिकां उदेति गीष्पतिर्यतो दिशौ हि तत्र दृश्यतां निरीक्षतेऽनु निर्निमेषन्यत्र युग्मतो हि नृन् अनाथनाथ रक्षकः सुनीलपर्वतप्रभुः नुमो वयं धराम्भितां नुमो वयं धराम्बिकां अपश्चिमा विदिक्षु दिक्षु पश्चिमा हि दिक्परा नवेन्दुवर्णसंनिभैर्विभासि बालुकाकनहि नृपालकस्थलेषु सस्यवन्ध्यभूषु राजते नुमो वयं धराम्भितां नुमो वयं धराम्बिकां प्रचण्डभानुरश्मिभिः प्रतप्त बालुकाकणाः मरुप्रदेशवारिधौ महार्हरत्नसंनिभाः प्रदीप्तिपुञ्जधारकाः प्रतर्पयन्ति नः परां नुमो वयं धराम्भितां नुमो वयं धराम्बिकां विभाततो विभावतीं विभोर्विभाव्य भव्यतां विभाततो विभावतीं विभोर्विभाव्य भव्यतां उपेक्षमान साधवो भवाब्धिहिंस्रनक्रकान् दरीषु कन्दरासु वा वसन्ति तुष्टभावतः नुमो वयं धराम्भितां नुमो वयं धराम्बिकां महीधरेन्द्रकोटरे परः सहस्रमूर्तयः शिवस्य शैलजावरस्य सार्धमाद्यया सदा भवन्ति यत्र पूजिता अमन्दभक्तजालकैः नुमो वयं धराम्भितां नुमो वयं धराम्बिकां निलिम्प निर्झरी नदी पुनाति यत्र नित्यशः स्वशीतलाच्छसीकरैः सुरान्बुधान् समं जनान् विधुर्मयूखजालकैर्नभस्तमोहि द्राग्यथा नुमो वयं धराम्भितां नुमो वयं धराम्बिकां सरिद्धि भानुनन्दिनी सितेतरच्छटाभया बिभर्ति गोपिका प्रभोः समत्वमाशुकान्तितः विलीयते सुरापगा शिवस्य मूर्धजक्रमे नुमो वयं धराम्भितां नुमो वयं धराम्बिकां नुमो वयं धराम्भितां
नुमो वयम धराम्बिका. धन्यवाद. साधु साधु. धन्यवाद धन्यवाद चंद्रभूषण जी महाभागा. अधुना प्रोफेसर सी एस राधाकृष्णन महाभागा स्वकीयां कवितां पठन्ति. प्रोफेसर सी एस राधाकृष्णन महाभागा. श्रूयते राधाकृष्णन जी. नमस्कार. नमः सर्वेभ्यः विशिष्य अत्र उपस्थितेभ्यः कवितल्लजेभ्यः. ह्यः यतिवर्यस्य स्वामिनः विवेकानन्दस्य जन्मदिनम् आसीत्. तेषाम् उपरि मया रचितं गानमेकं श्रावयामि. गानम् एतत् देशरागे निबद्धं वर्तते. भज मानस यतिं प्रतीतकीर्तिं भज मानस यतिं प्रतीतकीर्तिं विवेकानन्दं गुरुमूर्तिं भज मानस यतिं प्रतीतकीर्तिं प्रख्यात दत्तवंशतिलकं प्रख्यात दत्त वंशतिलकं पुष्णीश आचादितलकं प्रख्यात दत्त वंशतिलकं पुष्णीश आचादितलकं ब्रह्मनिरतं धर्मपरिपालकं ब्रह्मनिरतं धर्मपरिपालकं आर्तानां अभयवरदायकं भजमानस यतिं भक्तवाञ्छावितरण सुरकल्पं. कल्पशब्दस्य बहवः अर्थाः अत्र लक्ष्याः. भक्तवाञ्छावितरण सुरकल्पं शारदा रामकृष्ण तनयकल्पं शारदा रामकृष्ण तनयकल्पम् आस्वादित योगनिद्रातल्पम् आस्वादित योगनिद्रातल्पम् अर्चनीयं सर्वैः आकल्पम् अर्चनीयं सर्वैः आकल्पम् सप्तऋषिप्रभवं वरगात्रम् अत्यद्भुतादिसुन्दरनेत्रम् सप्तऋषिप्रभवं वरगात्रम् अत्यद्भुतादिसुन्दरनेत्रम् तप्तानां सुखकरातपत्रम् सुप्तानां तु प्रबोधकमित्रम् तप्तानां सुखकरातपत्रम् सुप्तानां तु प्रबोधकमित्रम् भजमानस यतिं प्रतीतकीर्तिम् दूरीकृत देशकार्पण्यं दूरीकृत देशकार्पण्यं दर्शित सर्व जीवकारुण्यं दर्शित सर्व जीवकारुण्यं रामकृष्ण गुरु शिष्यपरेण्यं रामकृष्ण गुरु शिष्यवरेण्यं यतिराजं तं दीनशरण्यं यतिराजं तं दीनशरण्यं भजमानस यतिं प्रतीतकीर्तिं विवेकानन्दं गुरुमूर्तिं भजमानस यतिं. धन्यवादः. श्रूयते श्रूयते श्रूयते. धन्यवादाः सी एस् राधाकृष्णमहाभागाः. अतीव शोभनं गानम् अस्माभिः श्रुतं श्रावितं अतिमनोहरमासीत्. अधुना प्रोफेसर् दीपक् कुमार् शर्माजी स्वकीयां कवितां पाठे. नमस्काराः. Do you listen me? Listen, sir.
श्रूयते सम्यक् मम कवितायाः शीर्षकः कथयति सा सरस्तस्य कम्पितः गभीर गहरारण्ये प्रवहमान वातैश्चैव श्वासस्तु पूटपाक शङ्कासः हस्ताभ्यां सुशयन्ति किञ्चित् कथयति सा चकिता संत्रष्टा रुग्णा च सा पश्यमे शरीरमये प्रत्यङ्गं मम बहु क्षताकीर्णं निरन्तरम् अनुभवामि अस्त्राघातोत्पाडितक्षतैश्च व्यथाम् इदानीमपि प्रशंसन्ति तथापि कथं नु केशर स्थावकः रूपं हि मम अनुपमेयम् इति मन्त्रविमोहितः दृष्टिव्यहता संसर्गे जानन्महमेतत् जानामि अहमेव ब्रह्माण्डसुन्दरी जानामि एतदपि मत्पर्शे सन्ति विपुलः सम्पदः मुक्ता प्रबालयज्ञः सर्वथा बहुविभूतिमयः खलु अहम् हा हठाश कुत्र अद्यमे अनन्या रूपमाधुरी हरित प्राच्यादलं मम दूरं प्रक्षिप्तं बलात् दिनं दिनं आदिगंत प्रसारिता शुभ्रालेपन राशि याति क्रमात् विगलनम् अहर्निशं महीनीतः संपदः त्वदीयै भ्रातृभिरपहृतः लुब्धैर्विवेकविहीनैः मदीयं वक्ष विस्फालनं तेषां तु नूयमेकं कर्म इदानीं नित्यं बहु प्रयोजनानि सन्ति तेषां कष्टं कष्टं भो बहु कष्टं मम कीटानुविद्धं वृक्षपत्रवत् शरीरं मे विदीर्णं तिरोहितं मनसः स्थैर्यमपि नियतम् अनवस्थां प्राप्यते मे शरीरं मनश्च कदापि रूपयोग गर्भोद्धता नासं नासीत् वा धराभिमानः मे शोहे कथं तथापि कथं वा मर्मोच्चरि कष्टं श्वास प्रश्वासहारकम् अमृतस्य पुत्रस्त्वम् अमृतस्य पुत्रस्त्वं शृणु सावहितं कथयतां त्वदीयान् भ्रातॄन् रूपसम्पत्सुरान् मम अमृतस्य तु नाशास्ति एवं ध्वंसेन सृष्टिः अत्रैव मूरत्वं तेषां नाहं वयसा वृद्धा केवलम् अनुभवस्तु मे चिरन्तनः कथयामि ततः सर्वे सन्ति मे निर्मलस्नेहभाजनं श्रीसंवर्धनं सर्वेषाम् अभिलषितं सर्वदा मम तवार्थमेव जीवाम्यहम् विनष्टे मम शरीरे कुत्र तु तदीयः स्थितिः अमृतत्वस्य वासना आरामसंरोचनम् अन्तरिक्षे मा उल्लङ्घय वासनायाः लक्ष्मणरेखां स्नेहात् कथयामि अकारण पादाघात भवनाक्षमा दीपताप सहनाक्षमा माताहं सर्वंसहा वसुन्धरा इति नमस्कारः. Thank you very much. Mr. Deepak Sharma. Our next performer is Professor Haridat Sharma. Kim Shruyate? Shruyate? Shruyate. Badatu Kripaya. Sada Jagarti Me Satvam. स्वदेशे वा विदेशे वा जयति सून्नतं मे स्वत्वम् स्वदेशे वा विदेशे वा मदीयां चेतनां संस्पृशति नूनं सदा मरवाणी
ममात्मनि संस्थिता बद्धा ममात्मनि संस्थिता बद्धा सुगुड़ा का कल्याणी प्रयच्छत्यूर्ज समुदिव्यम स्वदेशे वा विदेशे वा मनोरमते क्वचिद रामे मनोरमते क्वचिद रामे क्वचित सद्ग्रंथ वचने वा सुवाणी प्रेरयति चित्तम कदाचित काव्य रचने वा स्वकर्मणि योजयति गीता स्वकर्मणि योजयति गीता स्वदेशे वा विदेशे वा यदा पश्यामि नृत्यन्तीं सुरम्यां प्रकृतिरमणीं त्वाम् अमन्दानन्द संमग्नम् मनोमे याति रसवत्ताम् अहो सौन्दर्य सम्मोह स्वदेशे वा विदेशे वा अहो द्रुममालिका पर्णा विविध वर्णा वनोद्देशे प्रसूनानां सुरंजकता प्रसूनानां सुरंजकता वसन्ते कृतरुचिरवेशे मनोमे मोहयति वृष्टि स्वदेशे वा विदेशे वा स्वदेशे वा विदेशे वा भवेयं भवन मध्ये बहिर्भागे वागिताने वा पथिषु वीथिषु सलिले वने याने वा विमाने वा रमेहं चात्मनिष्ठ सन् स्वदेशे वा विदेशे वा स्वदेशे वा विदेशे वा अहं पश्यामि शिशुभावै अहं पश्यामि शिशुभावै सरन्तं त्विदं संसारं मनसि प्रपतन्ति बहुभावा समीक्ष्य च जगद्व्यवहारं तदा मां लेखयति शक्ति स्वदेशे वा विदेशे वा अहं युक्तोऽस्मि सुखदुःखै अहं युक्तोऽस्मि सुखदुःखै रणेकै रागविद्वेषै कदाचित् तरलितं चित्तं रुषा दयया बहुक्लेशै विविधभावै समाक्रान्त स्वदेशे वा विदेशे वा मनो मे रञ्जयति होली प्रकाशं नयति दीपाली विविध पूजोत्सवा देवाचनं व्रत धर्म गीताली स्वसंस्कारै जनो बद्ध स्वदेशे वा विदेशे वा सैवात्मा मनुष्योऽहं वृणोम्यावरण बहुजालं विविध रूपाणि सन्धार्य भ्रमामि इत्थं यथा कालं चलति मे जीवनं नाट्यं स्वदेशे वा विदेशे वा स्वदेशे वा विदेशे वा नमस्कार प्रोफेसर हरिदत्त शर्मा जी महाभागाः अधुना धन्यवादः अधुना डॉक्टर हर्षदेव माधव महोदयः स्वकीयां कवितां पठति महोदय ध्वनिः श्रूयते वा पूर्वं तस्य पूर्वं के सूचना अस्ति केचन एवं कंप्लेंट करोति तत्र न दृश्यते इति वीडियो न प्रवर्तनक्षमं वर्तते इति तस्मात् किं करणीयं सर्वेषां कृते वीडियो ऑडियो ओपन कर्तुं शक्यते वा न वा अधुना श्रूयते मम ध्वनिः न एवं श्रोतुं शक्यते प्रोफेसर टेलर जी यस् आम् भवतः कृते प्रश्नः सम पीपल दे कंप्लेंट दैट दे कैनॉट सी द वीडियो audio yes. they are hearing but they want to see the point okay, also all right let's yeah let's try yes okay please, we'll try please. All right so yeah, it'll be a little bit I have to promote to panelists so each poet will receive an invitation to promote to panelists you must accept the invitation so let's try yeah. okay so
All this control you have to do. You should not share that responsibility there. Yes, because it's a single person should do. Otherwise, confusion will come. I can't do it. It's reliant. I can initiate it, but each poet must accept the invitation. Surely. Okay. Yes. And if it's a big disaster, we'll try. We'll go back to sound. Yeah. Dwani, shruyate va. Shruyate. Oh, he's gone. पीड़ा घातक गुलिका पेन किलर्स वीडियो न चलती पठ्यता हर्षदेव माधव महोदय पीड़ा घातक गुलिका पेन किलर्स यथा पीड़ा घातक गुलिकाः पीड़ां न नाशयन्ति किन्तु विस्मारयन्ति पीड़ां काललवं यावत् पुनरपि पीड़ा तथैव तिष्ठति प्रतीक्षमाणा पीड़ा घातक गुलिका प्रभाव नाशार्थं तथैव संसार सुखानि विस्मारयन्ति संसार पीड़ां शाश्वतीं काललवं यावत् पेन किलर्स एज द पेन किलर टैबलेट्स डू नॉट क्योर द पेन्स but they only make the body forget the pain for some time, some moments. Again, the pain remains as it was, only waits till the end of the effect of the painkiller. Likewise, the material happiness makes us forget the pains of the world for some time. Ekavarasya parashabdaha, OTP. Pratidinam gamanagaman kale कार्यालय श्रमाधिक्य क्षणेषु रात्रौ कदाचित् निद्रायाः पूर्वं ततुष्के शवान् गच्छतो वीक्ष्य रेलवे स्थानके जनसंवर्दे परिचितं कमपि जनम् अनुभूय प्रवासे गृहवियोगकाले रुग्णशय्यायां पीडां द्वितीयाम् अनुभूय एकवारस्य पारशब्दवत् त्वं स्मर्यसे किन्तु कतिपयक्षणानन्तरं विस्मर्यसे जीवनमपि गच्छति निष्फलताम् One-time password. Every day, during my travel, during the tiresome hours of overtime in office, sometimes before my sleep at night, sometimes by observing the dead bodies on the crossroad, during recognizing any known person in the crowd of the railway station, in foreign tours, when I become far away from the house, in the sick bed, by spending the second painful time, I remember you like one time password. It is for God. God is for our OTP, but we forget him. But I forgot after a few minutes, and life also proceeds in vain. And third one is only in Sanskrit. GPRS. Chaladurbhashe, GPS, Vishvik Sthitis Gnana Sevayaha Prarambam Krutva, Gnatum Kamayeham, मे स्थिति तदा पठ्यते मया गंतव्य स्थानम कुत्र इति विचार मूढोहम मानचित्रम स्पृशामि सत्यम न दृश्यते श्रद्धा मानचित्र सिम्नि नास्ति असत्यम दृश्यते किंतु मार्गो न दृश्यते प्रणयस्य स्थानमपि नास्ति मानवतायाः संकेतम न जानन्ति सेवादातारः त्वमपि न दूरे न समीपे न स्वप्ने न जागरितावस्थायां न शब्दे न संकेते न उद्घोषणा भवति तब विषयका मम यानं स्थगितमस्ति अहम् अन्ते ममेव वैश्विकी स्थितिं ज्ञातुं प्रयते तदापि नैराश्यं प्राप्यते मम पुत्रकः सहसा वदति तात त्वं प्रौढोऽसि न जानासि जीपीएस चालन कौशलम् इति सर्वेभ्यो नमो नमः साधु साधु नमस्कारः नमस्कारः धन्यवादः हर्षदेव माधव महोदयः अधुना प्रोफेसर जैन ई एम हॉबेन फ्रॉम पेरिस प्रोफेसर पांडे मानी फर्स्ट जनार्दन हॉबेन फर्स्ट जनार्दन पांडे मणि प्रथमं आहूयेत समीचीनं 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 ध्वनि श्रूयते
श्रूयते जनार्दनमणि पाण्डे महोदयाः अधुना कविता पाठं करिष्यति तत्र कविता अभिरक्ष काशन शब्दिकाः प्रस्तुयन्ते ऐराग करंबित मंडन मंडित चारु चमत्तित हासयुते गुणगुंफित नंदित लोक समर्चित कंज पुरस्कृत भासनुते कमलासन कल्पित सर्व आदृत शौर सुसंस्थित मंगल नर्तित सुंदरी भाषी कुतः कविते तव नित्य मनिद्र दृगुत्पन पक्ष्म तति ही प्रसिता यजते प्रणये तव दिव्य मनिद्र दृगुत्पन पक्ष्म तति ही प्रसिता यजते मम सर्व समर्पित भाव कथा नुदिनम तव दिव्य वपुर भजते क्षणमेक पपीषद हो हृदयम् विरहम् नहिते सुभगे सहते पुनरप्यनुरक्तम् मणौ निभृतम् दयसेन कथम् वदरे कविते तव पूजन वंदन पुष्प समर्चन सत्कृति काल कला कलिता तव पूजन वंदन पुष्प समर्चन सत्कृति काल कला कलिता निखिला मम जीवन सार सुधा तव नेत्र कटाक्ष कुलोच्छलिता मधुरैरधरैर मृदुकैर वदनैः मम संस्कृति दुख कथा गलिता सदने विजने भुवने च भुवां मम नेत्र पथे कविते कविता सदने विजने भुवने च भुवां मम नेत्र पथे कविते कविता रसरूपमयी गुणवृत्तिमयी तमलंकृति मूर्तिमयी रचना विविधार्थ विचरचित शब्दमयी प्रतिता भुवने तव संघटना भवसागर सिद्धि रहस्य निरूपण विश्व विमोहन धर्म धना ननु दर्शय रूप मलक्षित माशु शुभे कविते तम शोक मना अंतिम तव मूर्तिमति छविरंबरतो वतरंत्यनिशम मनुजम नुदताम तव मूर्तिमति छविरंबरतो वतरंत्यनिशम मनुजम नुदताम तव लोक विलक्षण रूप निधिं चनुवीक्ष कवेर हृदयम रमिताम बहुजन्म समिहित सौख्य समाहित भाव सुधा मृदुताम तनुताम प्रविधाय शमम मणिना प्रणयम कविते जगताम जडताम हरताम प्रविधाय शमम मणिना प्रणयम कविते जगताम जडताम हरताम धन्यवाद शोभनम शोभनम धन्यवाद समीचीनम अतीव समीचीनम हृदयम आसीत् मणि पांडे मणि महाभागा धन्यवाद अधुना प्रोफेसर जैनी एम होविन will present his poem. Professor Hobin Amandrita Santi, Tesham Kavita Shrutamichha, Vajam Shushruva Santi. Sarvebhyo Mananiyebhyo Namaha. Namaskara. Shanti Ulasa, Radiance of Peace. Shantir Ulasa Anandat Utpadyate. Shantir ulasa anandat vigamyat atmajat tatha utpadyate adhuna vashyam lokesmin sa pratikshyate yasya ahimsa pratishtha yasya ahimsa pratishtha stityajyate tasya sannidhau vairas tatha cha lokanam हेयं दुःखं अनागतम् इति एवं उच्यते योगे इत्येवं उच्यते योगे सांख्याक्ये चैव शासने सूक्ष्मतः स्थूलपर्यन्तं सृष्टिः प्रक्रियया भवेत् अथ स्वधरा
sarvebhyo jivitebhya. Sarvebhyo jivitebhya. Kapila muni parascha bravid asti matta shantis tatrapya bhuvan jatiti nikataga jantaho vairahina siddhartho gautamascha prakatita suguno mitrata bhavanam tam bhikshubhya pradishatya sakalabhayaganam durachari garoti इति स्वघरा अथ अनिष्ट समर क्षेत्रे अनिष्ट समर क्षेत्रे जेलेंस्की अर्जुनादय करुणातो यन्ति धर्मार्थं शान्ति अथैवं मन्यते कश्चि अथैवं मन्यते कश्चि हर्षितो हर्षतस्तथा दिव्य हृष्ट्यादरा चैव विश्व शांति प्रभा भवेत् अथातो हृष्टि स्तुति हृष्टे शोभने देवांशो हृष्टे स्वर्गालोककलियके प्रविशामो अर्चिष्टोन्मत्ता दिव्ये तव मन्दिरे मायास्ते बह्नं यद्भिः भिन्नं रूढिः सर्वे भ्रातारः भवन्ति यात्रा सुपक्षस्तव सर्वे भ्रातारो भवन्ति यात्रा तव भावना इति उक्त्वा विरमामि धन्यवादः शोभनं शोभनं धन्यवादः अतीव समीचीनमासीत् प्रोफेसर हर्बेन इट् वास् वण्डर्फुल् And now, Professor K.V. Vasudevan, Mahabhaga. Kutra bhavati aham drashtum na shaknomi. Professor Vasudevan, kutra bhavati. Professor K.V. Vasudevan. Aham drashtum na shaknomi. Patitavyam. Mama shakdaha shruyate kimo. तर्हि अहं पठिष्यामि प्रथमं तावत् मम कविसमाजाय अर्थात् निर्भाग्यं पुरुषम् अधिकृत्य काचन शिखरिणि मुक्तरौ वराडोऽयं गृह्णात्विति मनसि कृत्वा पुरुदयं पुरस्ताद् विन्यस्तं मम किमपि वित्तं हि विधिना तदा निर्भाग्योऽहं यदि नयनः निर्भवति मे कथं वा यास्यामीति अहः विहिताक्षः समचरं वराणोऽयं गृह्णात्विति मनसि कृत्वा पुरुदयं पुरस्ताद्विन्यस्तं मम किमपि वित्तं हि विधिना तदा निर्भाग्योऽहं यदि नयनः निर्भवति मे कथं वा यास्यामीत्यहः विहिताक्षः समचरम् अथ अन्यर्मुक्तकं त्वरा सर्वेपि त्वरावन्तः दृश्यन्ते किन्तु किमर्थम् एतस्य त्वरा इति पृच्छते चेत् ते एवं वदति अन्यापदेशरूपेण विश्रा त्वरा इति मुक्तकस्य नामधेयं विश्रान्तस्सन् वदशु नग विश्रान्तस्सन् वदशु नग यत्क्षीणदेहो क्षीणदेहस्त्वमुच्चैः विश्रान्तस्सन् वदशु नग यत्क्षीणदेहस्त्वमुच्चैः नाहं षक्ष्येऽवधिक भविता तेन कालाधिपातः क्वैवं व्यग्रो व्रजसि रभसाद् क्वैवं व्यग्रो व्रजसि रभसाद् तत्रदये किं नु कार्यं नाहं जाने किमपि भवता
नानि योज्योऽस्ति भूयः पथिक शुनोः परस्परं सम्भाषण भवेद् विश्रान्तस्सन्मर्दशुनक यत् क्षीणदेहस्त्वमुच्चैः नाहं सख्ये पथिक भविता तेन कथाधिपात वैमं व्यग्रो वृजसि रभसाम् तत्र ते किन्तु कल्यं नाहं जाने किमिति भवता नानि योज्योऽस्मि भूयः स्वामींस्ते विपुलां श्रियं प्रतिदिनं चौरादिवर्गात्सद निर्निद्रं समपालयम् किमिह मां दण्डेन जघन्यसे सोन्नादेन शुनाद्यकेन चिदविज्ञानेन दृष्टोऽस्मि चेदेषामेन वधानरा किमु भवन् नीतिं न जानाति किं शुनः मानवान् प्रति अयं प्रश्नः स्वामिंस्ते विपुलां श्रियं प्रतिदिनं चौरादिवर्गात् सदा निर्निद्रं समपालयं किमिह मां दण्डेन जघन्यसे सोन्मादेन शुनाद्य केनचिद् अविज्ञातेन दृष्टोऽस्मि चेदेषा मेन वधानरा किमु भवन् नीतिं न जानाति किम् इति अथ अन्यत् एकं पुस्तकं सर्वेषामपि भूतले प्रतिदिनं होराश्चतुर्विंशतिर्वर्तन्ते खलु नास्ति कस्यचिदपि न्यूनास्ततो वाचिकाः. I'm sorry, your time is up. Kshamyatam. Samayah jatah. Kshamyatam. Dhanyavadah. Shrimati Varun. Adhuna dhanyavadah, Professor K.V. Vasudevan Mahabhagah. Dhanyavadah. Adhuna Dr. K. Varalakshmi Sugiyam Kavitam Padhishun Ichchati. Sa Adhuna Bhavishyati. Sarvebhya. Shrotam Shakyate Vah. श्रूयते पठ्यताम् वरलक्ष्मी महाभागा श्रूयते मम स्वरः श्रूयते वैश्विकसंस्कृतकविसम्मेलने अस्मिन् उपस्थितेभ्यः कवितल्लचेभ्यः सर्वेभ्यः नमांसि भूयांसि. भारतसप्तकम् इति कवितावाचनं प्रस्तौमि. अद्यास्तिक्यं प्रवृद्धं जगति भगवति प्रेमतत्त्वं विवृद्धं स्नेहोऽन्योन्यं विनूत्नः परिचयविभवः साहसं चाभिवृद्धं गाढकोऽपि प्ररोहः शुभगुणलतिका बालिकानां विलासः यश्चैतन्यमग्र्यं श्रुतममृतमहे श्रीभरे भारतेऽस्मिन् अद्यायोध्याभिरामो विलसति विजयी सैनिको भारतीयः सन्नद्धः साधु योद्धुं परमभिपतितुं तीक्ष्णशस्त्रास्त्रवर्षः दौर्भाग्यादात्ममुक्ते रघटनघटनाकारकः शान्तिपूर्णा कश्मीरश्रीः प्रणष्टा सुहृदममृतमहे श्रीभरे भारतेऽस्मिन् अद्यास्मन्नेतृतायाः सरणिगतिर्विश्वकल्याणकर्त्री व्याप्ता श्रेयस्करी च प्रबलमतिश्रुति लोकजाड्यप्रहर्त्री जाता दृष्टिर्जनानामभिमतिसरतुला सत्त्वसंस्थापनायाः संरब्धा शक्तिरेषा भवदमृतमहे श्रीभरे भारतेऽस्मिन् अद्यारब्धैकमत्यं दिशि दिशि विरसद्भारतानां समन्तात्
आधारालंबसूत्रं कृतिपरमवोचमात्रमासन्न लक्ष्यम् अक्षय्याजय्य मार्ग प्रसुरमर सुरचिज्योतिरुद्दीपितार्थम् निघ्नद्विघ्नान्धकारान् स्फुरदमृतमहे श्रीभरे भारतेऽस्मिन् अध्यायाताः सुविघ्नाः प्रतिहत विभवाः संप्रणष्टाः करुणाः अज्ञानं चाभिजाड्यं प्रहतं मुरुतरं गौरवं चाधिरूढं प्रज्ञानं संप्रूढं सकल हृदयचरी भक्तिरुच्चावचश्रीः स्थाने स्थाने प्रवृत्ता सममृतमहे श्रीभरे भारतेऽस्मिन् काश्यामद्येश्वरोऽयं नियमयति जनान् सत्यसङ्कल्पमूर्तिर्गङ्गा शृङ्गारनीराजनहितदा ज्ञानगङ्गा च नृणाम् सर्वा नार्यः समाना समसकलमता भर्तृसौख्यं लभन्ते स्वास्थ्यश्रीमत्कुटुम्भाः सुखममृतमहे श्रीभरे भारतेऽस्मिन् अद्य श्रद्धा समिद्धा परमविशदचिद्दीपिका ज्वालितान्ता अक्षम्यतां समयः जातः क्षम्यताम् अधुना धन्यवादः अधुना प्रोफेसर के विष्णु महाभागाः अहं द्रष्टुं न शक्नोमि कुत्र भवति श्रीमान् विष्णु नम्बूतिरि महोदय कुत्र नम्बूतिरि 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 प्रोफेसर विष्णु नम्बूतिरि न दृश्यते नागद इति मन्ये अत्र नापि नागद यतोहि नेक्स्ट् ऐ इन्वैट् प्रोफेसर् मेकमस् टेलर् टु रीड् पोयम् मोस्ट् वेल्कम् सर् मोस्ट् वेल्कम् धन्यवादः प्रथमं धन्यवादः धन्यवादः आम् प्रथमम् अहम् एकं लघु काव्यं पठामि मया रचितं मम अपेक्षया केचित् सरलं लपन्ति मम अपेक्षया केचित् गंभीरं बोधन्ति मम अपेक्षया केचित् मधुरं गायन्ति मम अपेक्षया न कोऽपि संस्कृते स्निह्यति द्वितीयं काव्यम् एतत् काव्यं सदानन्दमहोदयेन लिखितम् अहं तस्य कृते गायामि ओ समीचीनम् यत्रायन्ति जना समस्तजगतम् कार्यं हि कर्तुं मुदा नानाधर्मपरायण च सततं कर्तव्यनिष्ठा सदा सर्वे ते सुहृद स्वकर्मनिरता संवर्धयन्त च ताम् मैत्री प्रीतियुता वसन्ति जनता सा कान्बेरा राजथाम् Where people from all over the world come to work happily and all of them being friends, devoted to their duty, all always following different religious practices, they are being engaged in their own activities while contributing to the development of the city. People from different communities live in friendship and happiness. May the city of Canberra appear splendid. Dhanyavada. Namaskara. Ativa samichinraya shobhanam asit. Professor Taylor, thanks for that. Well, thank you. धन्यवादः धन्यवादः भवतः सम्यक् संस्कृतेन सम्यक् उच्यते
अतीव समीचीनम् उच्चारणं तु शुद्धं वर्तते. अधुना अधुना प्रोफेसर मुरली कृष्ण आर् जी प्रोफेसर मुरली कृष्ण आर् जी मुरली कृष्ण स्वकीयां कवितां पाठयिष्यति पठिष्यति आगच्छति इदानीं प्रोफेसर मुरली कृष्ण समीचीनं धन्यवादः धन्यवादः आगच्छन्तु प्रणमामि श्रीमन्तः सर्वेभ्यः आचार्येभ्यः प्रणामः मम कविता शीर्षकं विद्यते प्रज्ञापराधः एन अफेन्स आर क्राइम अगेनस्ट विजडम शार्दूलविक्रीडितं छन्दसः छन्दसि पञ्च श्लोकान् अहं श्रावयामि धन्यवादः समीचीनम् शास्त्र विशारदा सुकुशलाः विन्दन्ति मोहं यदा दोषाचार विचार लेश रहिताः कुर्वन्ति पापं धिया ज्ञात्वा कर्म निषिद्ध शास्त्रमनिशं ज्ञात्वा कर्म निषिद्ध शास्त्रमनिशं कुर्वन् हि यो भ्राजते शास्त्रं यस्य विरुध्यते सुरुचिरं प्रज्ञापराधं विदुः. ये जनाः ज्ञात्वापि अकर्म कुर्वन्ति तद् प्रज्ञापराधः इति उच्यते. इदानीं क्रैम् अगेनस्ट् विज़डम् बै प्लागरिज़म् यत्र रीसर्च् मध्ये छात्राः प्लागरिज़म् मध्ये कुर्वन्ति शाश्वत मोहकर्मणि रताः शोधकर्मणि रताः युञ्जन्ति त्रैलोचनम् त्रैलोचनम् ज्ञानं तृतीयं मनुजस्यलेतम् एट् प्रेजेण्ट् गूगल् केचित् शाश्वत मोहकर्मणि रताः युञ्जन्ति त्रैलोचनम् आरामेण विरामचिह्नसहितम् आरामेण विरामचिह्नसहितम् लुण्ठन्ति ज्ञानं यशः वित्तैः संस्तुतिपत्रवर्त्मयुगलैः शालावृकाः शोधकाः शालायां व्रियन्ते एते जनाः शालावृकाः शालावृक इति शब्दस्य शृगालः इत्यपि अर्थः विद्यते. वित्तैः संस्तुतिपत्रवर्त्मयुगलैः शालावृकाः वाचार्याः परनैष्टिकास्तु विरला शिष्यैकरक्षापराः वा आचार्याः कु आचार्याः वाचार्या परनैष्टिकास्तु विरला शिष्यैकरक्षापराः वाचार्या परनैष्टिकास्तु विरला प्रज्ञापराधं विदुः. ड्रिंकिंग आल्कोहल इज एसोसिएटेड विथ रिस्क alcohol increases risk and violence tathapi alcohol sevanam pragnyaparadha madhyam hanikaram sudha madhurasam likheta kinchit vruthah madvikam kaluna kaloka janitam stomena varshitam yajnena va stomarasaruga varshitam madvikam लोकजनितं स्तोमेन वा वर्षितं पीत्वा तत्त्वरजस्सुरार्चितसुधा आलाहलं तामसं वैराग्यं त्रिगुणात्मकं समयुतं वैराग्यं त्रिगुणात्मकं समयुतं जायेत मोक्षसुधीः. शुक्लश्वेतबलाहकैस्सुरुचिरैः विश्वम्भराराजते मेघाच्छादितधूमकेतुरिव वै राराजते पावकः वृत्तावृत्ततया बहिष्कृतमहो वृत्रासुरो बाह्ययम् धूमं विभ्रमकारकं नहि सुधी धूमं. स्मोकिङ्ग् इस् इञ्जुरियस् टु हेल्त् अन्तिमः श्लोकः.
अंतिम श्लोक क्षम्यताम् तदपि पठ्यताम् मुरली तदपि पठ्यताम् ओके सो नागराजन् महोदय नागराजु महोदयः स्वकीयां कवितां पठिष्यति नागराजन् महोदय नागराजु महोदयः नागराजु महोदय यु मस्ट् अन्म्यूट् प्लीज् अन्म्यूट् कर्तव्यं अन्म्यूट् नहि नेक्स्ट् वन् अधुना प्रोफेसर् ई आर् नारायणन् महाभागाः स्वकीयां कवितां पठिष्यति अत्रैव अस्मि अहम् अत्रैव अस्मि मम स्थाने तेषां सन्निवेशः नमस्कारः काननवर्णनं पतङ्गशोभास्फुरिताङ्गुराद्रुमा मृदम्बुसम्बन्धसुवृद्धकाण्डका फलन्ति नम्रा निबिडे वने मुदा परोपकारैकरतास्तपस्विना पदे पदे या भगवत्पदाश्रिता लता प्रवृद्धा क्रमश प्रपेदिरे सुभूषणत्वं व्रज काननद्रुमैर्वसन्तपुष्पाभरणैरवादित वनवलीमुखकैर्ननुपीयते मधुरशीतलितं सरितोजलं मरुतिवादिविशन्ति पिपासया मृगगणागतशङ्खमथाटवीं जलपिपासुभिराप्तमदैरिभैर्व्यगणयद्भिरिभन्धरमर्दनं ध्रुवमतानि नदीजलसंप्लवो हतभयैरपि केसरि सम्मुखै उपमृगेन्द्रमुपेत्य वने गज निजकरैर्शिशिचुर्जलसंभृतै शतमघोदिभि यत्र दिवौकसां पतिरिहैवरराजसकेसरी मृगपतिर्भगवत्पदमेत्यतं मधुरया परमादरया गिरा गुणनिधिं निजगात निजेप्सितं निजगदं जगदङ्गजवारण परमतानि मतानि मतिक्रमादरमतानि शताक्षमतानि च सुविशदं विशदं भविहीनभो विमृशते मृशते सततं मम कवितया वितया वितते तते गुरुदयोदितयादितया तया प्रदिशमे दिशमे नसिहीनकं कविगुणं विगुणं गुणसागर कृतिमतातिमतानुगुणं परं प्रभवता भवता भरिताशय परममानि ममानि शवाञ्चितं सुमतिनामति नाटकविप्लवं सुमुदितं मुदितं मुदितं विधिं कलयतल्लतयानसमाकुलं सहृदयैर्हृदयैकसुजीवकैर्विरमितं रमितं रसमाकुलम् इदानीं मार्गवर्णनं चित्रं विचित्रं ननु वाहनानां मार्गे गतिर्भीषणमातनोति यानस्य सञ्चालनवेगवृद्धौ पन्थास्तु न्यूनायत एव सर्व पुरोपयातस्य पुरप्रयातुं वेगप्रवृत्ति खलु वाहनानां मार्गप्रकामं प्रसृतेषु यानेषु अन्योन्य सम्मर्दभरं प्रवृत्त मार्गाधिमार्गं कतिचित् युवानो यानैरसङ्ख्यैर्परियातु कामा वियच्चरोत्कासदृशं भ्रमन्त प्रकाशयन्तश्च धनाढ्यतां स्वां नरःपुरस्तात् प्रतिरुद्धवर्त्मा पश्चात्तनीयानमुपेयुषीद्राक् वेगेन तं पातयितुं प्रवृत्ता स्वकीयधार्ष्ट्यं प्रकटीकरोति नमस्कारः धन्यवादः साधु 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 धन्यवादः धन्यवादः प्रोफेसर् नारायणन् महोदय अधुना निरञ्जन् मिश्रा महाभागाः तत्र अधुना कवितां पठिष्यति निरञ्जन् मिश्रा महाभागाः नमो नमः सर्वेभ्यः कविवर्येभ्यो नमस्कारः नमस्कारः इदानीं भूतवर्तमानयोः
तुलनात्मक रूपेण किंचित प्रस्तुयते यन्नूपुरेण भवति जन्नूपुरेण हृदये भवति स्म पूर्वम् तन्नाधुना विकसितैरपि दूरभाषैः श्रुत्यैव तत्तु हृदयं विशति स्म पूर्वम् असंस्पृश्य रन्ध्रमधुना प्रतियाति दूरम् यन्नूपुरेण भवति हृदये भवति स्म पूर्वम् तन्नाधुना विकसितैरपि दूरभाषैः श्रुत्यैव तत्तु हृदयं विशति स्म पूर्वम् संस्पृश्य रन्ध्रमधुना प्रतियाति दूरम् वस्त्राभृतेऽपि वदने मधुरं यदासीत् तन्नास्ति कृत्रिमरसेन विलेपितेऽपि आकर्षणं तु हृदयं हरति स्म पूर्वम् नैवाधुना हरति गा नेत्रमपीह गात्रम् नैवाधुना हरति नेत्रमपीह गात्रम् कूपे कुरंग नयनाधराभ्याम् जन्नर्तनम् स्वरचितम् भवति स्म पूर्वम् कूपे कुरंग नयनाधराभ्याम् यन्नर्तनम् स्वरचितम् भवति स्म पूर्वम् तत्त्वाधुना भवति भव्यतमेऽपि मञ्चे नूनं ह्यसङ्ख्यजनकल्पितसाधनेऽपि नूनं ह्यसङ्ख्यजनकल्पितसाधनेऽपि पूर्वं महानसगृहे करकङ्कणानां पूर्वं महानसगृहे करकङ्कणानां क्वानेन यन्मधुरता भवति स्म भोज्ये तन्नाधुना कुशलभोजनशास्त्रदक्षै आकल्पितेऽपि मधुरेऽपि च हट्टभोज्ये आकल्पितेऽपि मधुरेऽपि च हट्टभोज्ये अन्तिमं पद्यम् आसीत् पुराणपुरुषार्चनमेव पुण्यम् तेनैव जीवनवने रुचिरो वसन्तः आसीत् पुराणपुरुषार्चनमेव पुण्यम् तेनैव जीवनवने रुचिरो वसन्तः वृद्धाश्रमे स्वपुरुषस्य निवासभूमिम् वृद्धाश्रमे स्वपुरुषस्य निवासभूमिं कृत्वा सुखेन विलसन्त्यधुना सुपुत्राः वृद्धाश्रमे स्वपुरुषस्य निवासभूमिं कृत्वा सुखेन विलसन्त्यधुना सुपुत्राः धन्यवादः शोभनम् शोभनम् अतीव शोभनम् धन्यवादः नमस्कारः निरञ्जन मिश्राजी महाभागः अधुना ओ आर् देवनाथन् महोदयः भवता स्वकीय पाठः काव्यपाठः करणीयः नमस्सर्वेभ्यः विश्वसिमि मच्छब्दः सर्वैः श्रूयत इति श्रूयते श्रूयते नमस्सर्वेभ्यः दासः श्लोकत्रयं प्रस्थोष्यति तत्र प्रथमम् अन्तिमं च आनुष्टुभेन छन्दसा मध्यमं तावत् पृथिव्यां प्रथमं भगवद्वन्दनात्मकम् अनुष्टुप् श्लोकः एवं प्रस्तौति दासः
विरिञ्चियोनिं विक्रांत विश्वं विष्णुं विवाहनं विकाररहितं वंदे विनिद्राब्ज विलोचनं। भगवान विष्णु विरिंचि योनि ही विक्रांत विश्वः स्वयं विष्णु विवाहनः विनाम पक्षी विवाहनः विनिद्राब्ज विलोचनः एवं भूतोपि सह विकार रहितः इति विरिंचियो निम विक्रांत विश्वं विष्णुं विवाहनं विकार रहितं वंदे विनिद्राब्ज विलोचनं। द्वितीय श्लोकः काव्यश्रियः स्तोत्रपरः समस्त गुणसंयुतां निखिल दोष दूरे स्थितां विदर्भमुखमान्यसद्विविधरीति भास्वत्तनूं शताधिककविश्वर प्रथितवाक्यलब्धास्पदाम् अलंकृतिसुभूषितां हृदि करोमि काव्यश्रियं। समस्तगुणसंपदां संयुतां निखिलदोषदूरे स्थितां विदर्भमुखमान्यसद्विविधरीति भास्वत्तनूं शताधिककविश्वर प्रथितवाक्यलब्धास्पदाम् अलंकृतिसुभूषितां हृदि करोमि काव्यश्रियं। अंतिमश्लोकः अत्र वर्तमानानां सर्वेषां कवीनां स्तोत्रपरः। वयं तावत् कवयः, अत्र वर्तमानाः भवन्तः सर्वे कवयः, किन्तु कवित्वेन कविनाम्ना प्रसिद्धः शुक्राचार्यः, तेभ्यः शुक्राचार्येभ्यः अस्माकं विलक्षणता इदानीं वैलक्षण्यं प्रतिपाद्यते। कवीश्वरानहं वन्दे कवीश्वरानहं नौमि प्रज्ञाचक्षुस्समुज्ज्वलान् मधुरास्यवतो नित्यं देवभाषा विशारदान्। अत्र ध्वनिपरः अयम् अलङ्कारविशेषः, व्यतिरेकालङ्कारध्वनिः। सोऽपि कविः, वयं तावत् कवयः, भवन्तः सर्वेऽपि कवयः, किन्तु तस्य चक्षुषी हानिरासीत्। भवन्तः सर्वे प्रज्ञाचक्षुस्समुज्ज्वलाः। सः मधुरास्यवान्, मधु विषये रसभावः तस्य वर्तते। भवन्तः सर्वे मधुर आस्यवन्तः, देवभाषा विशारदाः भवन्तः सर्वे। सः असुरभाषा विशारदः, असुरगुरुः। तस्मात् अत्र नाम्ना शुक्राचार्यः भवतः सर्वेषां कृते न्यूनः इति अयम् अर्थः, यद्यपि न प्रकटीकृतः। ध्वनिरूपेण, अलङ्कारध्वनिरूपेण, व्यतिरेकालङ्कारध्वनिरूपेण असौ विषयः कृतः। कवीश्वरानहं नौमि प्रज्ञाचक्षुस्समुज्ज्वलान् मधुरास्यवतो नित्यं देवभाषा विशारदान् इत्युक्त्वा सर्वेषां कृते धन्यवादान् वितीर्य नमस्कृत्वा च अहं विरमामि। दासः धन्यवादः ओआर् देवनाथन् महोदयाः, अतीव समीचीनमासीत्। अधुना मयैव करणीयम् अक्षरक्रमशः मम नाम वर्तते, मयैव काव्यपाठः क्रियते। भृङ्गगीतम् इति काचन कविता मया पठ्यते। त्रिपाठीमहाभागैः ह्यः एकः निर्देशः कृतः, यदि आङ्ग्लभाषा अनुवादोऽपि यदि साकं साकं यदि दीयते चेत् तत् समीचीनं भवेत् इति। तस्मात् आङ्ग्ल अनुवादोऽपि दीयते मया। मरुद्गेहावासिन् मरुद्गेहावासिन् मुरहर भवत्पादनलिनद्वयी निर्यन्माध्वी मधुरिमसमास्वादकुतुकी। अयं चेतो भृङ्गो मम किमपि गायत्ययि विभो, हरे कृष्ण प्रीत्यैर्भवतु भवतो गीतकमिदम्।
O destroyer of Mura, the demon residing in the city of Guruvayur, this bee of my heart, yearning for the honey from your lotus feet, is humming this song to please you. O Krishna, be pleased with me. सदा नामोद्घोषैः मधुर मधुरेर भागवत कथा भागवत सत्कथाख्यानिर्नित्यैः दृश्येरपित भगवच्चारुचरितैः सदा नामोद्घोषैः मधुर मधुरेर भागवत सत्कथाख्यानैर् दृश्येरपित भगवच्चारुचरितैः प्रभो भक्त्युद्रेक प्रशमनमहनीय विजयते प्रभो भक्त्युद्रेक प्रसर महनीय विजयते भवक्षेत्रं विश्वाधिकहितकरं मारुतपुरं युवर सैंक्टम सैंक्टोरम अट गुरुवायूर द मोस्ट सॉर्टेड sought after destination of the world is always vibrant with the chanting of your names, Namodghosha, recitation of episodes, Bhagavata, Pravachanam, Ityadi, detailing your stotras and visual representation like Krishnatam and Kathakali of your exploits and all conducive to the generation of extreme devotion. Mahi vaigundhesmin prasumara mrudusmera lalitam vibhandam vishwalman adula rujirakara subhagam. Mahi vaigundhesmin prasumara mrudusmera lalitam vibhandam vishwalman adula rujirakara subhagam. Bhajan Sri Krishnam Tvam Sridajana samastarthadamaham bhavakhyan mukrasyam adhikaphayadat kandakivanat. I worship the Lord dwelling at this place known as the Vaikuntha of the earth. Guruvayur is known as Vaikuntha of earth. O Krishna, who provides all desires of the supplicants, who is the soul of the universe, pursuing the brightest luster, I beseech you for escape from this thorny forest of worldly pleasures, worldly existence. Bhavaranye ghore chiramihamaya nandanadhiya paribhraman varnanjita vivitha pushpeshwa viratam madhubhrandhya apitam geralam madhubhrandhyapitam geralam adhuna shandirehito hare tulpadabjam saranam upayatosmi bhagavan. Samaptah. Dhanyavadah. Hello? Hello. Yes. You can hear me? Yes, you. It was lovely. Shobhanam asi. Dhanyavadah. Ativa ramaniya. Adhuna. Asmagam priya. कविः प्रोफेसर पेन्ना मधुसूदन महाभागः सुगीनां कवितां पठिष्यन्ति. सर प्रणामः सर अहं सर्वान् कवितालजान् नमस्करोमि. भवता वीडियो प्रेरणया यत्किञ्च लिखितं तदद्य श्रावयितुम् इच्छामि. सर एतत् वीडियो द्रष्टुं शक्यते? वीडियो समस्या दृश्यते सर. समस्या अस्ति. केवलं अद्य काव्यं पठ्यताम्. एवं सर. प्रावृत्काल पयोद मध्य विलसत् विद्युत् प्रभाभास्वरा गर्जन मेघ निनाद धीर गहना नृत्यत् शिखंडिस्वरा नूनं डिंभ विलासहास मधुरा विद्वन मनोजित्वरी गायत्री ननु मोद शांति तपसां
स्थाने सदा संस्थिता प्रातः काल विभाकरस्य रुचिरे बिंबे स्थि माता सदा वैकालीन नभस्य मोघरचना संध्येव राराज्यते सद्विद्वज्जन पुण्यवृत्ति कलितां जिह्वां समध्यूषुषी व्यक्तासा मधुमास दिव्य सुषमा प्रत्यक्षमालोक्यते विश्वामित्र महर्षि दिव्य तपसां स्फेष्ठं तदेशा फलं तज्जिह्वाग्रमधिष्ठिता जनहिते चित्ते दधाना स्वयं गायत्रीति हि दिव्यनाम परमां शांतिं प्रदत्ते सदा नित्यं तस्य जपेन नश्यति भयं व्याधिर् यमस्यापि वा भक्त्यावेशित चित्तमेव जननी पादार्पणार्थं पदं तस्यादर्शन लालसस्य मनसः क्षोभैव चावाहनम् अर्घ्यं पाद्यमधार्ति भावजनितं नेत्रांबु नान्यज्जलं भावा मे हृदि मातृदर्शन वशात् नित्योदिताते सुमं नैवेद्यं ममकार भावरहितं देव्यै समस्तं जगत् देवी दर्शन दीपिता हि धिषणा नीराजनार्चा सदा सद्बोधांचित मानसं सुविमलं देव्यै तु मंत्रं सुमं सर्वं यन्मम देह हेतु विहितं तत्ते भवेदर्चनं नमामि मनसा यां तां नमामि वचसा हितां नमामि मनसा यां तां नमामि वचसा हितां न च मामितरा बुद्धिर् नयेदन्यत्र शंकरी नमो नमः धन्यवादः महोदय धन्यवादाः धन्यवादाः प्रोफेसर पेन्ने महोदयाः अधुना पुष्पा दीक्षित महाभागा स्वीयां कवितां पठिष्यति पुष्पा दीक्षित महाभागा नहि दृश्यते न आगता आगमिष्य अन्यस्मिन् नामधेये भविष्यति कदाचित् पाणिनि शोध संस्थानम् इति नाम्ना द्रष्टव्यम् पाणिनि शोध संस्थानम् संस्थानम् एवमेव कार्यशाला पाणिनीय कार्यशाला इदमेव इदमेव नाम वर्तते धन्यवादः स्पष्टम् पुष्पादीक्षित महाभागाः अवश्यम् आगच्छति आगच्छति नमस्कारः पुष्पादीक्षित महाभागाः नमस्कारः मुरली माधवन् महोदय सर्वेभ्यो नमः नमः नमो नमः प्रणम्यते प्रणम्यते सर्वान् अभिवाद्य कवितामेकां प्रस्तौमि नरास्ते के जगत्यस्मिन् विशाले नृत्यतीयं शाम्भवी शक्तिः तदीयं ताण्डवं दृष्ट्वा न कम्पन्ते नरास्ते के यदा सीमासु रक्तैरञ्जिता वीरा विहन्यन्ते तदा ये गीतवादित्रेषु रज्यन्ते नरास्ते के यदि ये नान्धसा संवर्धितो देह क्षुधाक्रान्तः कुलं तेषां समुच्छेत्तुं न लज्जन्ते नरास्ते के न पङ्क्तीनां समाधानं न शास्त्रार्थे गुणः कश्चित् न पङ्क्तीनां समाधानं न शास्त्रार्थे गुणः कश्चित् तथाप्यास्फोच्य कण्ठं ये विकत् थन्ते नरास्ते के साधु शब्दार्थौ न रीतिर्नो रसो नैव ध्वनिः कश्चित् न शब्दार्थौ न रीतिर्नो रसो नैव ध्वनिः कश्चित्
परम मंचे समासीना कवीयन्ते नरास्ते के अकारम नो इकारम नो उकारम नैव जानन्ति तथाप्युच्चै पुरस्कारै प्रशस्यन्ते नरास्ते के यतो राष्ट्रस्य रक्षार्थं धृतोऽयं मानुषो देह बलीयस्यागते शत्रौ न शङ्कन्ते नरास्ते के इतो धर्मस्य मर्यादा ततो रत्नस्य संभारः परीक्षान्तःक्रियां धर्मं न लङ्घन्ते नरास्ते के तपस्तप्तं कृतं दानं चितं पुण्यं श्रुतो वेदः नभस्यादित्यवल्लोके प्रकाशन्ते नरास्ते के सुता क्षामानना जीर्णै पटैराच्छादिता वामा विपत्ता वाप्त कामा येन याचन्ते नरास्ते के क्वचित् केनापि पुण्येनाप्यतेयं मानुषो देह क्वचित् केनापि पुण्येनाप्यतेयं मानुषो देह इतः संप्लुत्य मोक्षार्थं विचेष्टन्ते नरास्ते के इदानीम् एतदेव सारः धन्यवादः धन्यवादः वयम् अनुगृहीताः अधुना प्रोफेसर राजेन्द्र त्रिपाठी महाभाग स्वकीयां कविताम् राजेन्द्र त्रिपाठी महाभाग अन्म्यूट् कर्तव्यं कृपया निःश्रूयते भवान् No, you must unmute. Hello? Rajendra Misaji has not come? Shrute, Shrute. No, Rajendra Tripathi. Rajendra Tripathi. Tripathi. Shrute. Shrute, Shrute. Shrute. Sarvebhyo namo namah. Vaishvik chintanam id gitam prastavami. Dhani ayati. Dhani. ध्वनि श्रूयते श्रूयते वैश्विकं स्वास्थ्य संवर्धनं कामये वैश्विकं स्वास्थ्य संवर्धनं कामये शांति सद्भाव सौख्यं सदा कामये शांति सद्भाव सौख्यं सदा कामये हिंसकै कुत्सितै दुर्जनै दुष्कृतं हिंसकै कुत्सितै दुर्जनै दुष्कृतं हन्त हर्तुं सदा मंगलं कामये हन्त हर्तुं सदा मंगलं कामये वैश्विकं स्वास्थ्य संवर्धनं कामये संस्कृते रक्षणार्थं जनै संततं संस्कृते रक्षणार्थं जनै संततं लोकसेवाव्रतं सर्वदा कामये लोक सेवा व्रतं सर्वदा कामये वैश्विकं स्वास्थ्य संवर्धनं कामये विश्वबंधुत्व भावं समासाद्य वै विश्वबंधुत्व भावं समासाद्य वै राष्ट्रभक्तिं जनानामहं कामये राष्ट्रभक्तिं जनानामहं कामये वैश्विकं स्वास्थ्य संवर्धनं कामये
स्वार्थ सिद्धिं परित्यज्य लोके जनै स्वार्थ सिद्धिं परित्यज्य लोके जनै पीडितानां हितार्थं शुभं कामये वैश्विकं स्वास्थ्य संवर्धनं कामये वर्ण धर्माश्रमा जीवनस्यास्तया वर्ण धर्माश्रमा जीवनस्यास्तया संतु सत्यं शिवं सुंदरं कामये संतु सत्यं शिवं सुंदरं कामये वैश्विकं स्वास्थ्य संवर्धनं कामये दैवजामापदं विश्वव्याप्तव्यथां दैवजामापदं विश्वव्याप्तव्यथां कोरोनां नाशितुं साम्प्रतं कामये कोरोनां नाशितुं साम्प्रतं कामये वैश्विकं स्वास्थ्य संवर्धनं कामये धर्म भाषा विवादं परित्यज्य वै धर्म भाषा विवादं परित्यज्य वै मानवीयानुभूतिं मनसि कामये मानवीयानुभूतिं मनसि कामये वैश्विकं स्वास्थ्य संवर्धनं कामये शांति सद्भाव सौख्यं सदा कामये वैश्विकं स्वास्थ्य संवर्धनं कामये विरमामि जयतु भारतं जयतु संस्कृतं जयतु धन्यवादः धन्यवादः राजेन्द्र त्रिपाठी रसराज महाभागः समीचीनं अधुना डॉक्टर शंकरनारायण महाभागः स्वीयां कवितां पठिष्यति डॉक्टर शंकरनारायण महाभागः कुत्र भवति इति न जानामि तत्र तस्य नाम न दृश्यते लिस्ट् मध्ये न दृश्यते अन्यस्मिन् नाम्नि तस्य प्रवेशः भवेत् कदाचित् नामरूपान्तरणं कृत्वा नास्ति चेत् अदि लास्ट् वी केन् काल् अगेन् पुनः तेषाम् आह्वानं भविष्यति अधुना Professor Satyanarayan Chakravarti. Professor Satyanarayan Chakravarti. Sugiyam Kavitham Patishyati. Chakravarti Mahabhaga. Namasarve Bhu. Namo Namaha. Namo Namaha. Durvikshya Prapiditasya Afrika Mahadeshasya Ekam Chitram Drishtam Duradarshane Tasyaiva Anurananam Atra शीर्षकम् अस्ति नायाति निद्रा नयने नायाति निद्रा नयने निवन्धो त्वमेव जागर्षि प्रसुप्त अन्ने नासिक्य कोलाहलशब्दमात्रं विचित्रकब्बं रचयन्तु तेनु नायाति निद्रा नयने किं बाधते त्वां नु अहर्दिवं त्वां दैन्यं जनानां विवशी करोति उच्छिष्ट मात्र ग्रहणे रतस्य शिशुर मुखं त्वं स्मरसीति किं भो किं वा हिमांशोर किरणान्यवाधं येषां निवासे प्रविशन्ति नित्यं अलीक पाकाभिनयं करोति मातुर मुखं वा स्मरसीति किं भो उष्णे जले बालुकनं निधाय संस्थापयत्तावरणं पुनरिया दर्व्या च शब्दं असकृत् करोति निद्रा गता वेति निरीक्षते सा शेते च बालः जननी वचोभिः
बालुकना शीघ्रम अन्नं भवेन्नु दिदृक्षते पुत्र मुखं न माता अदृष्टमात्रं विनिपातयन्ति प्रतिक्षणं भाषणं चिंता मास्तु सदा क्रियन्ते कतिभ प्रयत्न तथापि अक्रोश अकारणं भो चंद्रे मनुष्यः निवसन्नु शीघ्रं नायाति बाष्पं न च मर्म पीड़ा आयाति स्वप्नः न च अश्रुलेशः क्षमा कथं तेषु करोषि ईश तेषां कृते भो करुणा वृथैव नायाति निद्रा नयनेनुबन्धो त्वमेव जागर्षि प्रसुप्तावन्ने नमस्कार सर्वेभ्यो नमस्कार Murani Madhavan Mahodaya, unmute Kartavyam Kripaya. Kadajit unmute Vismarana Bhavati Tasya. Adhuna Dhanyavadaha Chakrabarti Mahabhagaha Samichi Namasit. Adhuna Sudhi Kanetkar Mahabhaga Sugiyam Kavitam Patishit. Sudhi Kanetkar. Namaose Sarvebhyaha. श्रूये अहम श्रूये भवद्भि सम्यक सम्यक एवं प्रणामः फर्स्ट ऑफ ऑल आई विल लाइक टू स्टार्ट माय पोएट्री प्रेजेंटेशन विथ सरस्वती वंदनम हे विद्या परमेश्वरी स्रवतु मे स्फूर्तिर्हृदं भोरुहे सद्वासोस्तु नवास्तु बुद्धिरमला नित्यं चकास्तु स्वयं सेव्या संस्कृत भारती तदितर चार्वप्यनावश्यकम् भूत्यान्ते भव मां विभ्रुष्व हृदये त्वं भाहि भाषाम्बिके वक्रोक्तिस्ते मुकुट सुमणिर्लक्षणा व्यञ्जनाख्ये कर्णश्रीदे च पुनरुपमा कंठमाला रसाला वाक्यव्याप्तिर्मधुर रशना चित्प्रकाशश्च शुभ्रम् वासो मूर्तिर्मनसि इयं भ्राजतां देववाण्याः अच्छिन्नध्वान नित्या कविवर रसना वाहना गाहमाना निःश्वासैर्वीज्यमाना श्रवणतटपुटैः सादरं गृह्यमाणा पत्रेषु श्यामरेषा लिपिमय वपुषा या नरी नृत्यतेजा तस्यै वाण्यै जनन्यै नम इदमुदितं पूर्णतां सैवनीयात् आफ्टर दिस आई विल प्रेजेंट अ स्मॉल गजल विच इज स्पोकन बाय अ वुमन टू हर लवर द टाइटल इज किमर्थम सखे अकस्मात् प्रसक्तिः किमर्थम सखे विना संगमार्तिः किमर्थम सखे तवासंख्य मित्राणि रागीणि सन्ति मयि प्रेम युक्तिः किमर्थम सखे न रूपं न लोभो न मे कापि शोभा तथाप्यत्र दृष्टिः किमर्थं सखे वृथा स्वप्नलास्यं वृथा प्रेमलापाः वृथैव व्यथाप्तिः किमर्थं सखे विरक्तास्मि रक्तास्मि वा नैव जाने विचित्रानुभूतिः किमर्थं सखे अहो दुर्गमा दुःखदान्तैव याग्रे धृतासैव वीथिः किमर्थं सखे हृदि स्पन्दनानि स्फुटं वर्धयित्वा क्षणात् तत् समाप्तिः किमर्थं सखे अहं सैवते त्वं समे किन्तु मध्ये जनाराधनाग्निः किमर्थं सखे जनानां श्रुतेर्निष्ठुरा तत्र नित्यं प्रियाणां हि भुक्तिः किमर्थं सखे आई विल लाइक टू कंक्लूड माय पोएट्री प्रेजेंटेशन विथ अ स्तुति डेडिकेटेड टू लॉर्ड श्री कृष्ण दिस इज इन चंडी मीटर विलसति मम हृदि गोकुल बालो विषमय भुजग विमर्दन लीलः चपल चतुर मधुराक्षि विलक्षः प्रियजन विनयन रक्षण दक्षः रजसि सललति समेति न खेदम् विचरति जगदपि भाति तदेदम् वपुरति मधुवृषभानुसुताया
स्मरति मनसि पुलकाञ्चितकायः रचयति चटुलतरानिह खेलान् वलयति मुनिहृदयं प्रतिभावान् मदयति निजदयितामभिरामां जलधररुचिररीपुरुतान् माम् अमरतरुरपि कृपामुपमातुं प्रभवति न तव कथं स विभातु त्वयि महितचरितपालितधर्मे भवतु सततमनपेक्षरतिर्मे अभिलषितमुतनु ते गिरिधारी सह यदि विलसति कीर्तिकुमारी युगलमुदयतु तदेव मदन्ते यदधि निरवधि सुखानि रमन्ते स्तुतिकरमनुहरि मञ्जुलचण्डी मयदशकमुदित माधवलीलं वितरतु सुखमनुराग समेतं व्यरचि सरुचि भवदात्मजयेदम् इत्युक्त्वा प्रणमामि धन्यवादः नमो नमः अतीव समीचीनमासीत् अतीव समीचीनमासीत् अस्माकं कवितायाः भाविनि कालः अतीव समीचीनः वर्तते अतीव समीचीनमस्ति शोभनं शोभनम् अधुना पराम्ब श्री योगमायाजी स्वकीयां कवितां पठिष्यति पराम्ब श्री योगमाया तस्य नाम अन्यस्मिन् योगमाया अन्यस्मिन् नामधेये प्रविष्टो भवेत् पराम्ब इस् हियर् यस् यस् पराम्ब प्लीज् ओपन् अन्म्यूट् युवर् मैक् पराम्ब ओके आई केन् डू दिस् यस् यस् पराम्बजी प्लीज् अन्म्यूट् युवर् मैक् शीघ्रम् आगमिष्यति अस्तु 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 श्रूयते वा श्रूयते श्रूयते नमः सभायै सभापतिभ्यश्च कवितायाः शीर्षकं स्मृतिश्चेतना वेद वेदान्तशास्त्रेषु साराजते वेद वेदांत शास्त्रेषु साराजते ब्रह्मवेत्ता तु स्वल्पो हि सृष्टे स्थले ब्रह्मवेत्ता तु स्वल्पो हि सृष्टे स्थले विश्ववारासु कन्या सुजाता हिता आम्भृणी बाजयन्ती उभा भारती आम्भृणी बाजयन्ती उभा भारती रोमसादे बहुति युः पौलमी रोमसादे बहुति युः पौलमी राजकन्या मुनिर्वा सुधन्या सुता राजकन्या मुनिर्वा सुधन्या सुता सार्पराज्ञी सुमेधास्त्यगस्त्यश्वसा भक्तमीरारिफला कदा लालदेद साहि लीलावती सुत्रिता सारणी साहि लीलावती सुत्रिता सारणी बोधिता भास्कराचार्य कन्यामतिः बोधिता भास्कराचार्य कन्यामतिः अत्रि कन्यापि पित्रालये साधिका मन्त्रद्रष्ट्री स्वशक्त्या स्वपत्या त्यजे विज्जिका काव्यगीते विपञ्चीबति विज्जिका काव्यगीते विपञ्चीबति शस्त्रधारे तु लक्ष्मीर्न भीता कदा शस्त्रधारे तु लक्ष्मीर्न भीता कदा मृत्युपासेऽन्तरिक्षे मृता कल्पना अद्य जे गीयते भारती चेतना लिङ्गभेदस्तु गौणो यशो गीयते लिङ्गभेदस्तु गौणो यशो गीयते कर्मजैत्री बिजेत्री त्रिलोकीतले कर्मजैत्री बिजेत्री त्रिलोकीतले सत्यनिष्ठा तपोदान शान्ति चये साह्यनन्यातितीख्यासु भूमण्डले साह्यनन्यातितीख्यासु
भूमंडले कार्तज्ञ पुरस्सरं प्रणमान् निवेद्य विरमामि. साधु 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 धन्यवादः. धन्यवादः धन्यवादः अतीव समीचीनम्. अधुना अस्माकं ये तत्र पूर्वं प्रतिकर्तुं न शक्ताः सन्ति तेषां नाम पुनः पठ्यते. यदि तेषां सान्निध्यमस्ति चेत् अवश्यं ते आगत्य स्वीय पाठ काव्यपाठः करणीय इति अभ्यर्थना वर्तते. प्रोफेसर् के विष्णु नम्बूद्रि महाभागः. प्रोफेसर् के विष्णु नम्बूद्रि महाभागः. नम्बूतिरि न दृश्यते. न दृश्यते. पुनः अस्माभिः अवसरः दीयते इति प्रागेव उक्तं. तस्मात् नामग्रहणसमये यदि आह्वानसमये यदि तेषाम् असान्निध्यमस्ति चेत् यदि सान्निध्यं पुनः यदि लभ्यते चेत् अवश्यं ते कर्तुं शक् पारयन्ति. अधुना नागराजु महाभाग अधुना यदि वर्तते चेत् अवश्यं स्वकीयकाव्यपाठः करणीयः. नागराजु अत्र भवति. अन्म्यूट् करणीयम् इति वक्तव्यम्. नागराजु महोदय आगमिष्यति. आगमिष्यति आगमिष्यति आगमिष्यति. श्रूयते भो मम वचनं सम्प्रति? श्रूयते श्रूयते पठ्यताम्. धन्यवादाः भवतां सर्वेषामपि तत्र तत्र कविपुङ्गवानां सर्वेषां कृतेपि मम अत्यन्तं हार्दाः प्रणामाः. तत्र राधावल्लभत्रिपाठिमहाभागः, अभिराजराजेन्द्रमिश्रमहाभागः, पुनः हर्षदेवमाधव महाभागः, एतादृश उद्भटप्रतिभाशालिनः महाकवयः अस्यां सभायां विराजन्ते. तेषु सत्सु अहं कश्चन कीटसन्निभः जनः मदीयाम् अल्पीयसीं तत्र कवितां भवतां पुरस्ताद् उपस्थापयामि. कवितायाः मम शीर्षकमेतत् वर्तते तत्र कविता मतल्लिका इति. कवितायाः स्वरूपप्रतिपादकमेव एतत् काव्यं वर्तते. तद् अद्य पञ्चश्लोकात्मकम् एतत् काव्यं भवतां पुरस्ताद् उपस्थापयामि. तत्र केयं कवित्वमतिरार्द्रमनः किमेतत्, केयं कवित्वमतिः आर्द्रमनः किमेतत्, कोऽयं वचो मधुरिमा किमिदं हि वस्तु. नानारसोपहित सुन्दर पात्रता केत्यलोचयन् स्मृतिपथे रचयामि काव्यम्. रात्रिः प्रभातति विभान्ध्यति मन्दवातो झञ्झानिलत्यनलति क्षणदाकरोर्कः. रात्रिः प्रभातति विभान्ध्यति मन्दवातो झञ्झानिलत्यनलति क्षणदाकरोर्कः. चन्द्रच्युपेन्द्रतिनरोनरतिद्विर्चन्द्रच्युपेन्द्रतिनरोनरतिद्विपादिर्वैचित्रचवैचित्र्यचारुजगतिरचने हि काव्ये. भूमिस्सुरालयति भूमयति द्युलोकः, शैलो नवत्यनुरगत्य घतिः पुण्यम्. कालः कबन्धकतरङ्गति काव्यलोकः संसारसारफलकः सुहृदेकगम्यः. मन्मानसास्पदमिदं समुदञ्च दार्द्रस्वच्छन्दभावकलितं कमनीयरूपम्. प्राग्वागधीश्वर कवीन्द्रकृतिप्रमाणं काव्यं मयाव्यरचि साधुजनोपभोग्यम्. मन्मानसास्पदमिदं समुदञ्च दार्द्रस्वच्छन्दभावकलितं
कमनीय रूपम प्राग्वागधीश्वर कवींद्र कृति प्रमाणम काव्यम मया व्यरचि साधुजनोपभोग्यम मौनींद्र सन्निभ कवींद्र मुख प्रगीतम सारायितम सकल मानव जीवनस्य त्रैलोक्य शाश्वत शुभोदय हेतुभूतमास्वाद्यतां सहृदयैश्चिरजीविकाव्यम् आस्वाद्यतां सहृदयैश्चिरजीविकाव्यम् इति काव्यनामकम् एतत् पञ्चश्लोकात्मकं नाम कवितामतल्लिका नामकम् एतत् पञ्चश्लोकात्मकं काव्यं भवतां पुरस्तात् उपस्थाप्य आत्मानमहम् उपसंहरामि तत्र धन्यवादाः सर्वेभ्योपि महाकविभ्यः धन्यवादः अधुना समीचीनमासीत् नागराजु महोदयः अतीव समीचीनं हृदयं वर्तते अधुना अन्तिमः कविः तेषां नाम पूर्वं गृहीतमासीत् किन्तु ते न पारितम् अधुना आगन्तुम् अधुना यदि ते सन्निहितश्चेत् अवश्यम् आगन्तव्यः प्रोफेसर् शङ्करनारायणन् महोदयः शङ्करनारायणन् महोदयः शङ्करनारायण अन्यत् नाम भवति वा न न न कुत्र भवति शङ्करनारायणः शङ्करोदीति कृत्वा तस्य अन्तिमं नामधेयं वर्तते मङ्गलरूपेण ते नागताः इति मन्ये अवश्यं कविता काव्यसमवाय कविसमवायस्य अधुना परिसमाप्तिः भवेत् न अधुना करेक्ट् समयं समयः कृत्यं वर्तते यदि यतोहि एक वादनात् पञ्चदशनिमेषाः अधुना अतीताः वन् अवर् फिफ्टीन् मिनिट्स् वन् पायिण्ट् वन् फैव् एवं समीचीना वर्तते समये एव सर्वं परिसमाप्तं समीचीनमस्ति अधुना केरलीयेन एक शङ्करभगवत्पादेन विरचितां कवितां विरचितं श्लोकम् अत्र श्रावयित्वा अस्य कविसमवायस्य समाप्तिः करणीय इति अभिलषति तस्मात् तद् श्लोकं पठित्वा तदनन्तरं कार्तज्ञप्रदर्शनं प्रकाशनं भविष्यति आरूढप्रौढवेगप्रविजितपवनं तुङ्गतुङ्गं तुरङ्गं चेलं नीलं वसान करतलविलसल्काण्डकोदण्डदण्ड रागद्वेषादिनानाविधमृगपटली भीतिकृद्भूतभर्ता कुर्वन्नाखेडलीलां परिलसतु मनः कानने मामगीने इति शम् अधुना डाक्टर् ई आर् नारायणन् महोदयाः अस्य समित्याः उपसंयोजकाः सन्ति ते आमन्त्रिताः सन्ति अधुना कार्तज्ञप्रदर्शनाय प्रोफेसर् ई आर् नारायण महोदयः सर्वेभ्यो नमस्कृत्य सर्वप्रथमम् अस्य विश्वसंस्कृतसम्मेलने कविसम्मेलने तस्य आयोजनं कृतवद्भ्यः आचार्येभ्यः मक्कोमस् टैलर् महोदयेभ्यः येषाम् अश्रान्तपरिश्रमेण अयं कार्यक्रमः सम्यक् समभूत् तस्मात् सर्वप्रथमं टैलर् महाभागेभ्यः धन्यवादं ज्ञापयामि अनन्तरम् अस्याः कविसम्मेलनस्य उद्घाटनं कृतवद्भ्यः अभिराजराजेन्द्रमिश्रमहोदयेभ्यः कविपुङ्गवेभ्यः कार्तज्ञं विदनोपि राधावल्लभत्रिपाठीमहोदयेभ्यः येषाम् आध्यक्षे इयं कविसभा प्रवृत्ता तेभ्यः अपि कार्तज्ञं विदनोमि अस्य संयोजनार्थम् अग्रे बहु कर्म कृतवन्तः मम आचार्याः पि सि मुरळीमाधवन् महोदयाः एतेभ्योपि कार्तज्ञं विधनोमि आहत्य समुपस्थितेभ्यः सर्वेभ्यः कविभ्यः
श्रोतृभ्यः सहृदयेभ्यः एकेनैव वाक्येन कार्तज्ञं विदीर्य विरमामि विस्तरात् धन्यवादः नमस्कारः सर्वेषां ये भागभागिनः सन्ति समेषां तत्र कार्तज्ञं प्रदर्शयामि प्रकाशयामि वस्तुतः विशिष्य प्रोफेसर मेकमस् टेलर महोदयाः तेषाम् आदेशेन निर्देशेन साहाय्येनैव एतत् सर्वं भगीरथप्रयत्नेन कर्तुं वयं प्रभवामः तद् पूर्णं जातमिति महान् सन्तोषः धन्यवादः काव्यरसमयीं वेळाम् अधुना परिसमाप्यते सर्वेषां धन्यवादाः वस्तुतः विशिष्य उद्घाटकाः अस्माकं आदरणीयाः प्रोफेसर् अभिराजराजेन्द्रमिश्रा महाभागाः एवम् अध्यक्षपदवे पदवीम् अलङ्कृताः प्रोफेसर् राधावल्लभत्रिपाठी महाभागाः अन्ये ज्ञानेन वयसा प्रतिभया च अग्रे गताः सन्ति बहवः कवयः तेषां समेषां तत्र स्वागतं व्याहृत्य कृतज्ञतां पुनरुक्त्वा विरमामि नमस्कारः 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 सर्वेषां धन्यवादः अधुना क्लोस् क्रियते आं सर्वं सर्वं श्रूयते एवम् एवं सर्वं समीचीनं नमस्कारः नमस्कार त्रिपाठी महाभागानां नमस्कारः ते प्रोफेसर त्रिपाठी वॉज अप टू द लास्ट ही वॉज हियर विद अस एंड प्रोफेसर राजेंद्र मिश्रा जी टू ऑल ओके नमस्कार नमस्कार नमस्कार